आइए प्रतिक्रमण का प्रारंभ करते हैं। आसन से नीचे उतरकर पूर्व तथा उत्तर दिशा की ओर मुंह करके श्री सीमंधर स्वामी को अथवा गुरु महाराज या गुरुजी महाराज हो तो उन्हें सविधि तिकुत्तो के पाठ से 3 बार वंदन करें। तिकुत्तो आयाहिणम पयाहिणम करेमि वंदामि नमंसामि सक्कारेमि सम्मानेमि कल्याणम मंगलम देव्यम चेय्यम पज्वासामि मथेन वंदामि। तिकुत्तो आयाहिणम पयाहिणम करेमि वंदामि नमंसामि सक्कारेमि सम्मानेमि कल्याणम मंगलम देव्यम चेय्यम पज्वासामि मथेन वंदामि। तिकुत्तो आयाहिणम पयाहिणम करेमि वंदामि नमंसामि सक्कारेमि सम्मानेमि कल्याणम मंगलम देव्यम चेय्यम पज्वासामि मथेन वंदामि। श्री सिमंदर स्वामी जी एवं गुरु महाराज की आज्ञा है देवसी प्रतिक्रमण 24 करने की। नमो अर्यंताणम नमो सिद्धाणम नमो आयर्याणम नमो वज्रायणम नमो लोय सव्व सावणम एसो पंच नमोकारो सव्व पावपणासनो मंगलाणम च सव्यसिं पद्मम हवि मंगलम। इच्छाकारिणं संधि स भगवम ईर्यावय्यं पडिकमामि इच्छामिच्छामि पडिकमुम ईर्यावय्याय विराणाय गमनागमने पाणकमने बियकमने हर्यकमने ओसा उत्तिंग पणग दग मट्टी मकड़ा संताना संकमणे जे मे जीवा विराया एगिंद्या बेइंद्या तेइंद्या चौरेंद्या पंचेंद्या अभिहया वत्तिया लेसिया संगाया संगटिया पर्याविया किलामिया उद्धविया ठाणा उठाणं संकामिया जीविया वौरव्या तस्मिच्छामि दुक्कडम। तस्स उत्तरीकरणेनं पायचित्तकरणेनं विसोहीकरणेनं विसल्लीकरणेनं पावणं कम्माणं निगायन ठाय ठामि कौसगम अनथ उसस्येणं निसस्येणं खास्येणं छियणं जम्भायेणं उड्डुवेणं वायनिसगेणं भमलिये पित्तमुच्चाय सुहुमें अंग संचालें सुहुमें खेल संचालें सुहुमें डिट्ठी संचालें एवमायि एहिं आगारेहिं अभगो अविराय्यो हुज्जमे कौसगो जाव अर्यन्ताणं भगवंताणं नमोकारणं न पारिमि तावकायं ठाणेनं मोणेनं जाणनं। एक एक लोगस को ध्यान कीजिए। अप्पाणं वोसिरामि लोगस्स उज्जोयोगरे धम्मतित्थ यरे जिने अर्यन्ते कित्त इसम चौविसंपि केवली उसभ मजियं च वन्दे संभवम अभिनन्दनं च सुमं च पौमपहं सुपासं जीर्णं च चन्दपहं वन्दे सुवयं च पुफ्फदन्तं सियल सिज्जंस वासुपुजं च विमलमनन्तं च जीर्णं धम्मं शान्तिं च वन्दामि कुन्तुमरं च मल्लिं वन्दे मुनिस्वयं नमिजिणं च वन्दामि रिठनेमिं पासं तवद्दमानं च एवमय अभिथुवा विहूय रयमला पहिण जर्मणा चौविसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वन्दे मय्या जे ए लोकसोत्तमा सिद्धा आरुग्य भोहिलाभं समाहिवरमुत्तमं दिन्तु चन्दे शून्यं मल्यरा ऐचेसु अय्यं पयासैरा सागर गंभीरा सिद्धा सिद्धि मम संतो। नमो अरिहंताणम कहकर ध्यान पालें। काउसग में आर्त ध्यान रौद्र ध्यान ध्याय हो, धर्म ध्यान शुक्ल ध्यान न ध्याय हो। काउसग में मन वचन और काया चलित हुई तो तस्मिच्छामि दुक्कडम। लोगस्स उज्जयोगरे धम्मतित्थयरे जिने हरियन्ते कित्तैसं चौविसंपि केवली उसभ मजियं च वन्दे संभवम अभिनन्दनं च सुमं च पौमपं सुपासं जीर्णं च चन्दपं वन्दे सुवयं च पुफ्फदन्तं सियल सिजंस वासुपुजं च विमलमनन्तं च जीर्णं धम्मं शान्तिं च वन्दामि कुन्तुमरं च मल्लिं वन्दे मुनिस्वयं नमिजिणं च वन्दामि रिठ्ठनेमिं पासं तवद्धमानं च एवमे अभिथुवा विहूय रयमला पहिण जर्मरणा चौविसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वन्दीय मह्या जे ए लोगस्स उत्तमा सिद्धा आरुग्य भोहिलाभं समाहिवरमुत्तमं निन्तु चन्देषु निम्मलेरा ऐचेषु अयं पयासैरा सागर वरगंभीरा सिद्धा सिद्धि मम दिसंतु। बायां घुटना ऊंचा करके नीचे विराजे साहब। नमोत्थुणम अरिहंताणम भगवंताणम आयिगराणम तिथ्याराणम स्वयं संबुद्धाणम पुरीसुतमाणम पुरीस्याणम पुरीश्वर पुंडर्याणम पुरीश्वर गंधत्यणम लोकोत्तमाणम लोकनाणम लोकयाणम लोकपैवाणम लोकपज्योग्राणम अभयदयानम चक्षुदयानम मग्गदानम शरणदयानम जीवदयानम बोहिदयानम धम्मदयानम धम्मदेशाणम धम्मनायकाणम धम्मसारिणम धम्मवर चौरंत चक्कवटिणम दीवोत्ताणम शरणगैपैठाणम अपडिहयवर्णाणम दंसंधराणम व्यटछोमाणम जिनानम जावयानम तिन्नानम तार्याणम बुद्धानम बोहयानम मुत्तानम मोयगाणम सव्वणुणम सवदर्शीनम शिव मयल मरुव मनंत मखय मुवाबह म पुनराविति सिद्धि गई नाम देम ठाणम संपत्ताणम नमो जिनानम जीवयानम नमो तुणम अरिहंताणम भगवंताणम आयिगराणम तिथ्यराणम स्वयं संबुद्धाणम पुरुषोत्तमाणम पुरीस्याणम पुरीश्वर पुंडर्याणम पुरीश्वर गंधत्यणम लोकोत्तमाणम लोकनाणम लोकयाणम लोकपैवाणम लोकपज्योगराणम अभयदयानम चक्षुदयानम मग्गदानम शरणदयानम जीवदयानम बोहिदयानम धम्मदयानम धम्मदेशानम धम्मनायकाणम धम्मसारिणम धम्मवर चौरंत चक्कवटिणम दीवोत्ताणम शरणगैपैठाणम अपडिहयवर्णाणम दंसंधराणम व्यट छौमाणम जिनानम जायाणम तिन्नाणम तार्याणम बुद्धाणम बोहयाणम मुत्ताणम मोयगाणम सवनुनम सवदर्शीनम शिव मयल मरुव मनंत मखय मौवाभा म पुनरावृत्ति सिद्धि गई नाम दे ठाणम संपाव्यु कामाणम नमो जिनानम जीवभयानम। 3 बार वंदना करें। तिकुत्तो आयाहिणं पयाहिणं करेमि वन्दामि नमंसामि सकारेमि सम्मानेमि कल्याणं मंगलं देव्यं चेय्यं पज्वासामि मथेन वन्दामि। तिकुत्तो आयाहिणं पयाहिणं करेमि वन्दामि नमंसामि सकारेमि सम्मानेमि कल्याणं मंगलं देव्यं चेय्यं पज्वासामि मथेन वन्दामि। तिकुत्तो आयाहिणं पयाहिणं करेमि वन्दामि नमंसामि सकारेमि सम्मानेमि कल्याणं मंगलं देव्यं चेय्यं पज्वासामि मथेन वन्दामि। श्री सिमंदर स्वामी जी एवं गुरु महाराज की आज्ञा है देवसी प्रतिक्रमण करने की। इच्छामीणं भन्ते तुभ्यं अब्बनुनाय समाने देवसियं पडिकमणं ठायमि देवसी नान दंसन चरिता चरित तवयार चिंतवनथं करेमि कौसगं। नमो अर्यन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायणं नमो लोये सव्वसावणं ऐसो पंच नमोकारो सव्व पावपणासनो मंगलानं च सव्यसिं पद्मं हवे मंगलम। 3 बार वंदना करें। तिकुतो आयाहिणं पयाहिणं करेमि वंदामि नमंसामि सकारेमि सम्मानेमि कल्याणं मंगलं देव्यं चेय्यं पज्वासामि मथेन वंदामि। तिकुतो आयाहिणं पयाहिणं करेमि वंदामि नमंसामि सकारेमि सम्मानेमि कल्याणं मंगलं देव्यं चेय्यं पज्वासामि मथेन वंदामि। तिकुतो आयाहिणं पयाहिणं करेमि वंदामि नमंसामि सकारेमि सम्मानेमि कल्याणं मंगलं देव्यं चेय्यं पज्वासामि मथेन वंदामि। प्रथम सामयिक आवश्यक करने की आज्ञा है। करेमि भन्ते सामय्यं सावजं जोगं पच्छकामि जाव नियमं पज्वासामि दुह्यं तिव्यनं न करेमि न कारयामि मनसा वयसा कायसा तस्स भन्ते पडिक्कमामि निंदामि गरियामि अप्पाणं भोसिरामि। इच्छामि ठामि कौसगं जो मे देवस्यो अय्यारो कहो कायो वायो मानस्यो उसुतो मगो अकपो अकर्णिजो दुजाओ दुचिंत्यो अनायारो अनिच्छ्यो वो असावग्ग पावगो नाणे तह दंसने चरिता चरिते सुये सामाये तीर्णं गुत्तीर्णं चौणं कसायणं पंचणं मनुवयानं तीर्णं गुणवयानं चौणं शिखावयानं वारसव्यस सावगदमस जम खंड्यं जम वैरयं तस्मिच्छामि दुक्कडं। तस्स उत्तरी कर्णेनं पायचित कर्णेनं विसोहि कर्णेनं विसल्ली कर्णेनं पावनं कमानं निगयन ठाय ठामि कौसगं अनथ उससियणं निससियणं खासियणं छियणं जम्भायणं उड्डयणं वायनि सगेणं भमलिये पित्तमुचाय सुहुमें अंग संचालें सुहुमें खेल संचालें सुहुमें डिठि संचालें एवमाय एहिं आगारेहिं अबगो अविरायो हुज्जमे कौसगो जाव अर्यंतानं भगवंतानं नमोकारणं न पारेमि ताव कायम ठाणेनं मोनेनं जाणेनं। नन्यानु आचार का ध्यान करें। अप्पाणं वो सिरामी आगमे तिव्य पणते तंजा सुत्तागमे अथागमे तदुभयागमे। इस तरह 3 प्रकार आगम रूप ज्ञान के विषय में जो कोई अतिचार लगाओ तो आलोम। जम्बाइदम बच्चा मेलम हिणखरम अचकरम पहिणम विनहिणम जोघिणम गोसिनम सुट्टुदिणम दुट्टु पुलिचम अकाले कौ सजाओ काले न कौ सजाओ असजाय सजायम सजाय न सजायम भणता गुणता विचारता। ज्ञान और ज्ञानवंतों की अविनाशात्मा की हो तो तत्सालोम। अरियंतो महादेवो जावजीजाय सुसावनो गुरुणो जिणपणतम तत्तम इय सम्मतम मयगयम परमत्थ संथवो वा सुदिट्ठ परमत्थ सेवना वावी वामन कूदंसन वज्जना य सम्मत सदना इय सम्मतस पंचयारा पयाला जाणी वा न समायरे वा तंजा त्यालोम शंका कंखा वितिगिच्छा परपासंड प्रशंसा परपासंड संथवो। इस प्रकार श्री समकित रत्न पदार्थ के विषय जो कोई अतिचार लगाओ तो आलोम। वीतराग के वचन में शंका की हो, पर दर्शन की आकांक्षा की हो, धर्म के फल में संदेह किया हो, पर पाखंडी की प्रशंसा की हो, पर पाखंडी का परिचय किया हो, मेरे सम्यक रूप रत्न पर मिथ्यात्व रूपी रज में लगाओ तो आलोम। पहला स्थूल प्राणतिपात वीरमन व्रत के विषय जो को अतिचार लगाओ तो आलोम। रोषवश गाढ़ा बंधन बांधा हो, गाढ़ा गाँव गाला हो, अवयव का छेद किया हो, अधिक भार भरा हो, भात पानी का विच्छेद किया हो, जो मैं देवस्वैयारो कहो तस आलोम। दूजा स्थूल नशावाद वीरमन व्रत के विषय जो को अतिचार लगाओ तो आलोम। सहसाकार से किसी के प्रति कूड़ा आल दिया हो, एकांत में गुप्त बातचीत करते व्यक्ति पर झूठा आरोप लगाया हो, अपनी स्त्री के मर्म प्रकाशित किया हो, मृषा उपदेश दिया हो, झूठा लेख लिखा हो, इन अतिचारों में से मुझे कोई अतिचार लगाओ तो तस आलोम। तीजा स्थूल अदत्तादान वीरमन व्रत के विषय जो को अतिचार लगाओ तो आलोम। चोर की चुराई वस्तु ली हो, चोर को सहायता दी हो, राज्य विरुद्ध काम किया हो, कूड़ा तोल कूड़ा माप किया हो, वस्तु में बेल संबेल किया हो, इन अतिचारों में से मुझे कोई अतिचार लगाओ तो तस आलोम। चौथा स्थूल स्वदार संतोष परदार विवर्जन रूप मैथुन वीरमन व्रत के विषय जो कोई अतिचार लगाओ तो आलोम। इतरीय परिगैया से गमन किया हो, अपरिगैया से गमन किया हो, अनंग क्रीड़ा की हो, पराय का विवाह कराया हो, काम भोग की तीव्र अभिलाषा की हो, इन अतिचारों में से मुझे कोई अतिचार लगाओ तो तस आलोम। पांचवा स्थूल परिग्रह परिमाण व्रत के विषय जो कोई अतिचार लगाओ तो आलोम। खेत वस्तु का परिमाण अतिक्रमण किया हो, हिरण सुवर्ण का परिमाण अतिक्रमण किया हो, धन्य दान का परिमाण अतिक्रमण किया हो, दोपत चौपत का परिमाण अतिक्रमण किया हो, कुवीय धातु का परिमाण अतिक्रमण किया हो, जो मैं देवस्व अय्यारो कहो तस आलोम। छठे दिशी व्रत के विषय जो कोई अतिचार लगाओ तो आलोम। ऊंची दिशा का परिमाण अतिक्रमण किया हो, नीची दिशा का परिमाण अतिक्रमण किया हो, तिरछी दिशा का परिमाण अतिक्रमण किया हो, क्षेत्र बढ़ाओ, क्षेत्र का परिमाण भूल जाने से पंथ का संदेह पड़ने पर आगे चलाओ तत्सालोम। सातवां उपभोग परिभोग परिमाण व्रत के विषय जो कोई अतिचार लगाओ तो पचकाण उपरांत सचित कार किया हो, सचित परिबद्ध कार किया हो, अपकार किया हो, दुपकार किया हो, तुच्छौषधि कार किया हो, इन अतिचारों में से मुझे कोई अतिचार लगाओ तो तत्सालोम। 15 कर्मदान संबंधी जो कोई अतिचार लगाओ तो आलोम। इंगाल कमे, वण कमे, साड़ी कमे, भाड़ी कमे, फोड़ी कमे, दंत वाणिज्य, लख वाणिज्य, रस वाणिज्य, केस वाणिज्य, विष वाणिज्य, जंत पीलन कमे, नीलंचन कमे, दवगी दावणिया, सरदह तलाय शोषणिया, असही जन पोषणिया, इन अतिचारों में से मुझे कोई अतिचार लगाओ तो तत्सालोम। आठवें अनथ दंड वीरमण व्रत के विषय जो कोई अतिचार लगाओ तो आलोम। काम विकार पैदा करने वाली कथा की हो, बंड कुचेष्टा की हो, मुखरी वचन बोला हो, अधिकरण यानी हिंसाकारी उपकरणों का संग्रह किया हो, उपभोग परिभोग अधिक बढ़ाया हो, इन अतिचारों में से मुझे कोई अतिचार लगाओ तो तत्सालोम। नवमें सामयिक व्रत के विषय जो कोई अतिचार लगाओ तो आलोम। मन वचन और काया के अशुभ योग प्रवर्ताएं हो, सामयिक की स्मृति न रखी हो, समय पूर्ण हुए बिना सामयिक पाली हो, इन अतिचारों में से मुझे कोई अतिचार लगाओ तो तत्सालोम। 10वें देशावकाशिक व्रत के विषय जो कोई अतिचार लगाओ तो आलोम। नियमित सीमा के बाहर की वस्तु मंगवाई हो, भिजवाई हो, शब्द करके चेताया हो, रूप दिखाकर अपने भाव प्रकट किए हो, कंकर आदि फेंक कर दूसरों को बुलाया हो, इन अतिचारों में से मुझे कोई अतिचार लगाओ तो तत्सालोम। 11वें प्रतिपूर्ण पौषध व्रत के विषय जो कोई अतिचार लगाओ तो आलोम। पौसत में सैया संथारा न देखा हो या अच्छी तरह से न देखा हो, प्रमार्जन न किया हो, अच्छी तरह से न किया हो, उच्चार पासन की भूमि को न देखी हो या अच्छी तरह से न देखी हो, पूंजी न हो या अच्छी तरह से न पूंजी हो, उपवास युक्त पौषध का सम्यक प्रकार से पालन न किया हो, इन अतिचारों में से मुझे कोई अतिचार लगा हो तो तस् आलोम। 12वें अतिथि संविभाग व्रत के विषय जो कोई अतिचार लगा हो तो आलोम। अचित वस्तु सचित पर रखी हो, अचित वस्तु सचित से ढांकी हो, साधुओं को भिक्षा देने का समय टाल दिया हो, दान नहीं देने की बुद्धि से अपनी वस्तु दूसरे की गई हो, ईर्ष्या भाव से दान दिया हो, इन अतिचारों में से मुझे कोई अतिचार लगा हो तो तत्सालोम। अपश्चिम मारणतीय सल्लेना जूसना आरणाय पंचियारा जाणीवा न समैरवा तंजात्यालोम। इह लोगा संसपोगे, परलोगा संसपोगे, जीव्या संसपोगे, मरणा संसपोगे, काम भोगा संसपोगे तत्सालोम। 18 पापस्थान आलोम। प्राणतिपात, मृषावाद, अदत्तादान, मैथुन, परिग्रह, क्रोध, मान, माया, लोभ, राग, द्वेष, कलह, अभ्याख्यान, पेशून्य, पर परिवाद, रति अरति, माया, मृषावाद, मिथ्या दर्शन, शल्य, इन 18 पापस्थानों में से किसी का सेवन किया हो, सेवन कराया हो और सेवन करते हुए को भला जाना हो तो अनंत सिद्ध केवली भगवान की साक्षी से तत्सालोम। इच्छामि आलोम जो में देवसु अय्यरो कहो कायो वायो मानस्यो सुतो मगो कपो कर्णिजो दुजाओ दुचिंत्यो अनायारो अनिच्छ्यवो असावग पावगो नाने तह दंसने चरिता चरिते सुये सामये तीणम गुतीणम चौणम कसायणम पंचनम मनुवयानम तीणम गुणवयानम चौणम शिखावयानम वारस वियस सावग दमस जम खंड्यम जम विरयम तस् आलोम। नमो अरिहंताणम कहकर ध्यान पालें। काउसक में आर्त ध्यान, रौद्र ध्यान ध्याय हो, धर्म ध्यान, शुक्ल ध्यान न ध्याय हो। काउसक में मन वचन और काया चलित हुई हो तो तस्मिच्छामि दुक्कडम। प्रथम सामयिक आवश्यक समाप्त हुआ। 3 बार वंदना करें। तिकुतो आयायणम पयायणम करेमि वंदामि नमम सामी सक्कारेमि सम्मानेमि कल्याणम मांगलम देव्यम चेय्यम पज्वासामि मथेन वंदामि। तिकुतो आयायणम पयायणम करेमि वंदामि नमम सामी सक्कारेमि सम्मानेमि कल्याणम मंगलम देव्यम चेय्यम पज्वासामि मथेन वंदामि। तिकुतो आयायणम पयायणम करेमि वंदामि नमम सामी सक्कारेमि सम्मानेमि कल्याणम मंगलम देव्यम चेय्यम पज्वासामि मथेन वंदामि। दूसरा चौस्तव आवश्यक की आज्ञा है। लोगस्स उद्योगरे धम्मतिथयरजिणे अर्यन्ते कित्तैसं चौविसंपि केवली उसभमजिं च वन्दे सम्भवम् अभिनन्दनं च सुमं च पौमपं सुपासं जीर्णं च चन्दपं वन्दे सुयं च पुफदन्तं सियल सिजंस वासुपुजं च विमलमनन्तं च जीर्णं दमं शान्तिं च वन्दामि कुन्तुमरं च मल्लिं वन्दे मुनिस्वयं नमिजीर्णं च वन्दामि रिठनमिं पासं तवद्धमानं च एवं मय अभित्वा विहूय रयमला पहिण जर्मणा चौविसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वन्दे मय्या जे ए लोकस्य उत्तमा सिद्धा आरोग्य भोविलाभं समाहिवरम् उत्तमं निन्तु चंदेसु निम्मलेराय चेसु अयं पयासेरा सागर वरगंभीरा सिद्धा सिद्धि मम दिसंतु। दूसरा चौस्तव आवश्यक समाप्त हुआ। 3 बार वंदना करें। तिकुत्तो आयाहिणं पयाहिणं करेमि वंदामि नमं सामी सक्कारेमि सम्मानेमि कल्याणं मंगलं देव्यं चेय्यं पज्वासामि मथेन वंदामि। तिकुत्तो आयाहिणं पयाहिणं करेमि वंदामि नमं सामी सक्कारेमि सम्मानेमि कल्याणं मंगलं देव्यं चेय्यं पज्वासामि मथेन वंदामि। तिकुतो आयाहिणं पयाहिणं करेमि वंदामि नमं सामी सक्कारेमि सम्मानेमि कल्याणं मंगलं देव्यं चेय्यं पज्वासामि मथेन वंदामि। तीसरा वंदन आवश्यक की आज्ञा है। दोनों घुटने उकड़ू करके विराजें। इच्छामि खमा समनो वंद्यो जावनी जाय निस्याय अनुजान में म्योगम निस्सिहि अहो कायम काय। संफासं खमनिजो भे किलम अपकिलंताणं बहु सुबणं भे दिवसो वैकंतो जत्ता भे जवणी जमचम भे खामेमि खमासमनो देवस्यम वैकमम आवश्याय पडिकमामि खमासमनाणं देवस्याय आसायनाय तिथि सन्नयराय जम किंचिम इच्छाय मन दुकड़ाय वय दुकड़ाय काय दुकड़ाय कोहाय माणाय मायाय लोहाय सव कालियाय सव मिच्छो वयाराय सव दमय कमणाय आसायणाय जो मे देवस्वयरो कौ तस खमासमनो पडिकमामि निंदामि गर्यामि अपाणं वोसिरामि इच्छामि खमासमनो वन्द्युं जावनि जाय निस्याय अनुजानमे म्युगम निस्सहि अहो कायम काय संपासम खमनिजो भे केलमु अपकेलंताणं बहु सुबणं भे दिवसो वैकंतो जत्ता भे जवणी जमचम भे खामेमि खमासनो देवसं वैकमम आवश्याय पडिकमामि खमासमनानं देवस्याय आसायणाय तिथि सनराय जम किंचिम इच्छाय मन दुकड़ाय वै दुकड़ाय काय दुकड़ाय कोहाय माणाय मायाय लोहाय सव कालियाय सव मिच्छो वयाराय सव धम्मय कमणाय आसायणाय जो मे देव स्वयारो कहो तस खमासमनो पडिकमामि निंदामि गर्यामि अपाणं भोसिरामि। तीसरा वंदना आवश्यक समाप्त हुआ। 3 बार वंदना करें। तिकुत्तो आयहिणं पयाहिणं करेमि वंदामि नमं स्वामी सक्कारेमि सम्मानेमि कल्याणं मंगलं देव्यं चेय्यं पज्वासामि मथेन वंदामि। तिकुत्तो आयहिणं पयाहिणं करेमि वंदामि नमं स्वामी सक्कारेमि सम्मानेमि कल्याणं मंगलं देव्यं चेय्यं पज्वासामि मथेन वंदामि। तिकुत्तो आयाहिणं पयाहिणं करेमि वंदामि नमं स्वामी सक्कारेमि सम्मानेमि कल्याणं मंगलं देव्यं चेय्यं पज्वासामि मथेन वंदामि। चौथे प्रतिक्रमण आवश्यक की आज्ञा है। बायां घुटना ऊंचा रखकर विराजे अथवा खड़े रहें। आगमे तिविहे पणते तंजा सुत्तागमे अथागमे तदुभयागमे, इस तरह 3 प्रकार आगम रूप ज्ञान के विषय जो को अतिचार लगाओ तालुम जम वाई दम बच्चा मेलम हिणखरम अचखरम पयहिणम विनयहिणम जोगिनम गोसिनम सुट्टु दिनम दुट्टु परिचयम अकाले कौ सजाओ काले न कौ सजाओ असजय सजयम सजय न सजयम बणता गुणता विचारता ज्ञान और ज्ञानवंतों की अविनय आशात न की हो तो तस्मै छामि दुक्कड़म। अरिहंतो महादेवो जावज्जीवाय सुसाहुनो गुरुणो जिन पणतम तत्तम यसम्मतम मयगयम परमत्थ संथवो वा सुदिट्ठ परमत्थ सेवना वावी वावण कुदंसन व जना यसम्मत सद्धना यसम्मत स पंचयारा पेयाला जाणे व न समैरवा तंजा त्यालोम शंका कंखा विधिगिच्छा परपासंड प्रशंसा परपासंड संथवो। इस प्रकार श्री समकित रत्न पदार्थ के विषय जो को अतिचार लगाओ तो आलोम वीतराग के वचन में शंका की हो, पर दर्शन की आकांक्षा की हो, धर्म के फल में संदेह किया हो, पर पाखंडी की प्रशंसा की हो, पर पाखंडी का परिचय किया हो, मेरे सम्यक्त रूप रत्न पर मिथ्यात्व रूपी रज मेल लगा हो तो तस्मै छामि दुक्कड़म। पहला स्थूल प्राणतिपात वीरमन व्रत के विषय जो को अतिचार लगा हो तो आलम रोष वश गाढ़ा बंधन बांधा हो, गाढ़ा घाव गाला हो, अवयव का छेद किया हो, अधिक भार भरा हो, बात पानी का विच्छेद किया हो, जो मैं देव स्वयरो कहो तस्मै छामि दुक्कड़म। दूजा स्थूल मशावात वीरमण व्रत के विषय जो को अतिचार लगाओ तो आलम सहसाकार से किसी के प्रति कूड़ा दिया हो, एकांत में गुप्त बातचीत करते व्यक्ति पर झूठा आरोप लगाया हो, अपनी स्त्री के मर्म प्रकाशित किया हो, मृषा उपदेश दिया हो, झूठा लेख लिखा हो, इन अतिचारों में से मुझे कोई अतिचार लगाओ तो तस्मै छामि दुक्कड़म। तीजा स्थूल अदत्तादान वीरमण व्रत के विषय जो को अतिचार लगाओ तो आलम चोर की चुराई वस्तु ली हो, चोर को सहायता दी हो, राज्य विरुद्ध काम किया हो, कूड़ा तोल कूड़ा माप किया हो, वस्तु में बेल संबेल किया हो, इन अतिचारों में से मुझे कोई अतिचार लगाओ तो तस्मै छामि दुक्कड़म। चौथा स्थूल स्वदार संतोष परदार विवर्जन रूप मैथुन वीरमण व्रत के विषय जो के अतिचार लगाओ तो आलम इतरीय परिगया से गमन किया हो, अपरिगया से गमन किया हो, अनंग क्रीड़ा की हो, पराय का विवाह कराया हो, काम भोग की तीव्र अभिलाषा की हो, इन अतिचारों में से मुझे कोई अतिचार लगाओ तो तस्मै छामि दुक्कड़म। पांचवा स्थूल परिग्रह परिमाण व्रत के विषय जो को अतिचार लगाओ तो आलम खेत वस्तु का परिमाण अतिक्रमण किया हो, हिरण सुवर्ण का परिमाण अतिक्रमण किया हो, धन धान का परिमाण अतिक्रमण किया हो, दोपत चौपत का परिमाण अतिक्रमण किया हो, कुए धातु का परिमाण अतिक्रमण किया हो, इन अतिचारों में से मुझे कोई अतिचार लगाओ तो तस्मै छामि दुक्कड़म। छठे दिशा व्रत के विषय जो कोई अतिचार लगाओ तो आलम ऊंची दिशा का परिमाण अतिक्रमण किया हो, नीची दिशा का परिमाण अतिक्रमण किया हो, तिरछी दिशा का परिमाण अतिक्रमण किया हो, क्षेत्र बढ़ाया हो, क्षेत्र का परिमाण भूल जाने से पंथ का संदेह पड़ने पर आगे चला हो तो तस्मै छामि दुक्कड़म। सातवां उपभोग परिभोग परिमाण व्रत के विषय जो कोई अतिचार लगाओ तो आलम पचकाण उपरांत सचित कार्य किया हो, सचित परिबद्ध कार्य किया हो, अपक कार्य किया हो, दुपक कार्य किया हो, तुच्छोष अधिकार किया हो, इन अतिचारों में से मुझे कोई अतिचार लगाओ तो तस्मै छामि दुक्कड़म। 15 कर्मादान संबंधी जो कोई अतिचार लगाओ तो आलम इंगाल कमे वण कमे साड़ी कमे बाड़ी कमे फोड़ी कमे दंत वाणिज्य लख वाणिज्य रस वाणिज्य केस वाणिज्य विष वाणिज्य जंत पीलन कमे नीलंचन कमे दवगी दावणिया सरदह तलाय शोषणिया असही जन पोषणिया, इनमें से कोई अतिचार लगाओ तो तस्मै छामि दुक्कड़म। आठवें अनर्थ दंड वीरमण व्रत के विषय जो कोई अतिचार लगाओ तो आलम। काम विकार पैदा करने वाली कथा की हो, बंड कुचेष्टा की हो, मुखरी वचन बोला हो, अधिकरण यानी हिंसाकारी उपकरणों का संग्रह किया हो, उपभोग परिभोग अधिक बढ़ाया हो, इन अतिचारों में से मुझे कोई अतिचार लगा हो तो तस्मिच्छामि दुगुणम। नवमे सामयिक व्रत के विषय जो कोई अतिचार लगा हो तो आलम मन वचन और काया के अशुभ योग प्रवर्ताए हो, सामयिक की स्मृति न रखी हो, समय पूर्ण हुए बिना सामयिक पाली हो, इन अतिचारों में से मुझे कोई अतिचार लगा हो तो तस्मिच्छामि दुगुणम। 10वें देशावकाशिक व्रत के विषय जो कोई अतिचार लगा हो तो आलम नियमित सीमा के बाहर की वस्तु मंगवाई हो, भिजवाई हो, शब्द करके चेताया हो, रूप दिखाकर अपने भाव प्रकट किए हो, कंकर आदि फेंक कर दूसरे को बुलाया हो, इन अतिचारों में से मुझे कोई अतिचार लगा हो तो तस्मिच्छामि दुगुणम। 11वें प्रतिपूर्ण पौषध व्रत के विषय जो कोई अतिचार लगा हो तो आलम पौषध में सैया संथारा न देखा हो या अच्छी तरह से न देखा हो, प्रमार्जन न किया हो या अच्छी तरह से न किया हो, उच्चार पासन की भूमि न देखी हो या अच्छी तरह से न देखी हो, पूंजी न हो या अच्छी तरह से न पूंजी हो, उपवास युक्त पौषध का सम्यक प्रकार से पालन न किया हो, इन अतिचारों में से मुझे कोई अतिचार लगा हो तो तस्मिच्छामि दुगुणम। 12वें अतिथि संविभाग व्रत के विषय जो कोई अतिचार लगा हो तो आलम अचित वस्तु सचित पर रखी हो, सचित से ढांकी हो, साधुओं को भिक्षा देने का समय टाल दिया हो, दान नहीं देने की बुद्धि से अपनी वस्तु दूसरे की गई हो, ईर्ष्या भाव से दान दिया हो, इन अतिचारों में से मुझे कोई अतिचार लगा हो तस्मिच्छामि दुगुणम। अपश्चिम मानत्यम सल्लेना जूस्नारणाय पंचियारा जाने व न समैरवा तंजा त्यालुम इह लोगा संसपोगे परलोगा संसपोगे जीव्या संसपोगे मरणा संसपोगे काम भोगा संसपोगे जो मे देव स्वयरो कहो तस्मिच्छामि दुगुणम। इस प्रकार 14 ज्ञान के, 5 दर्शन के, 60 12 व्रतों के, 15 कर्मदान के, 5 संलेखना के, इन 99 अतिचारों में से किसी भी अतिचार का जानते अजानते मन वचन काय से सेवन किया हो, कराया हो, करते हो को भला जाना हो तो अनंत सिद्ध केवली भगवान की साक्षी से तस्मिच्छामि दुगुणम। 18 पापस्थानालयों प्राणतिपात, मृषावाद, अदत्तादान, मैथुन परिग्रह, क्रोध, मान, माया, लोभ, राग, द्वेष, कलह, अव्याख्यान, पेशून्य, पर परिवाद, रति, अरति, माया, मृषावाद, मिथ्या दर्शन, शल्य, इन 18 पापस्थानों में से किसी का सेवन किया हो, सेवन कराया हो और सेवन करते हो को भला जाना हो तो अनंत सिद्ध केवली भगवान की साक्षी से तस्मिच्छामि दुगुणम। इच्छामि पडिक्कमं जो मे देवसु अय्यारो कहो कायो वायो मानस्यो सुतो उमगो अकपो अकर्णिजो दुज्जाओ दुचिंत्यो अनायारो अनिच्यवो असावग पावगो नाणे तह दंसने चरिता चरिते सुये सामये तीर्णम गुत्तीर्णम चौणम कसायणम पंचणम मनुवयानम तीर्णम गुणवयानम चौणम सिखावयानम वारस व्यस सावगदमस जम खंड्यम जम विरयम तस्मिच्छामि दुगुणम। तस्स सव्वस देवस्य सय्यारस दुभास्य दुचिंत्य दुचिठ्यस आलोयंतो पडिक्कमामि। 3 बार वंदना करें। तिकुतो आयाहिणम पयाहिणम करेमि वंदामि नमम सामी सक्कारेमि सम्मानेमि कल्याणम मंगलम देव्यम चेय्यम पज्वासामि मथेन वंदामि। तिकुतो आयाहिणम पयाहिणम करेमि वंदामि नमम सामी सक्कारेमि सम्मानेमि कल्याणम मंगलम देव्यम चेय्यम पज्वासामि मथेन वंदामि। तिकुतो आयाहिणम पयाहिणम करेमि वंदामि नमम सामी सक्कारेमि सम्मानेमि कल्याणम मंगलम देव्यम चेय्यम पज्वासामि मथेन वंदामि। श्रावक सूत्र पढ़ने की आज्ञा है। दाहिना घुटना ऊंचा रखकर बिराजे। नमो अरिंताणम नमो सिद्धाणम नमो आर्याणम नमो वज्राणम नमो लोये सव्व सावणम ऐसो पंच नमोकारो सव्व पावपणासनो मंगलाणम च सव्यसिम पडमम हवे मंगलम। करेमि भन्ते सामय्यम सावजम जोगम पच्छकामि जाव नियमम बज्वासामि दुव्यम तिव्यणम न करेमि न कार्व्यमि मनसा वयसा कायसा तस्स भन्ते पडिकमामि निंदामि गरियामि अप्पाणम भोसिरामि। चत्तारि मंगलम अरिहंता मंगलम सिद्धा मंगलम साहु मंगलम केवली मणतो धम्मो मंगलम। चत्तारि लोगोत्तमा अरिहंता लोगोत्तमा सिद्धा लोगोत्तमा साहु लोगोत्तमा केवली पणतो धम्मो लोगोत्तमा। चत्तारि शरणं पवजामि अरिहंते शरणं पवजामि सिद्धे शरणं पवजामि साहु शरणं पवजामि केवली पणतम धम्मं शरणं पवजामि। अरिहंतों का शरणा, सिद्धों का शरणा, साधुओं का शरणा, केवली प्ररूपित दया धर्म का शरणा। चार शरणा दुखरना मंगल करना औरन शरणों को जो भवि प्राण याद रे तो अक्षय अमर पद होय। इच्छामि पडिकमं जो मे देव स्वयरो कहो कायो वायो मानस्यो सुतो मगो अकपो अकर्णिजो दुजाओ दुचिंत्यो अनायारो अनिच्छ्यो असावग पावगो नाणे तह दंसने चरिता चरिते सुये सामये तीणम गुत्तीणम चौनम कसायणम पंचनम मनुवयानम तीणम गुणवयानम चौनम सिखावयनम वारस व्यस सावग दमस जम खंड्यम जम भैरयम तस्मिच्छामि दुगुणम। इच्छा कारणम संदिस भगवम इर्यावय्यम पडिकमामि इच्छम इच्छामि पडिकमम इर्यावय्याय विरहणाय गमनागमने पाणकमणे बियकमणे हर्यकमणे ओसा उत्तिंग पण ग the ग मट्टी मकड़ा संताना संकमणे जे मे जीवा विराया एक इंदिया बे इंदिया ते इंदिया चौरिंदिया पंचेंदिया अभिहया वत्या लेस्या संगाया संगट्टिया पर्याव्या किलामिया उदव्या ठाणा उठाणम संकामिया जीव्या वौरव्या तस्मिच्छामि दुक्कडम। आग में तिवे पणते तंजा सुत्तागम्य अथागम्य तदुभयगम्य इस तरह 3 प्रकार आगम रूप ज्ञान के विषय जो कोई विचार लगाओ तो आलम। जं वैदं वच्चामीलं हिणखरम् अचखरं पहिणं विनहिणं जोगिणं गोसिनं सुट्टुदिणं दुट्टुपडिचं अकाले कौ सजाव काले न कौ सजाव असजाय सजायम सजाय न सजयम भणता गुणता विचारता ज्ञान और ज्ञानवंतों की अविनाशात्मा की तो तस्मिच्छामि दुगुणम। दंसन सम्मत परमत्त संथवो वा सुदिट्ठ परमत्त सेवना वावी वावण कु दंसन वजना य सम्मत सदना य समनोवासिनं सम्मत स पंचियारा पयाला जाणे व न सुमैरी व तंजा त्यालोम शंका कंका वितिकिच्छा पर पासंड पसंसा पर पासंड संथवो। इन 5 अतिचारों में से जो कोई अतिचार लगाओ तो तस्मिच्छामि दुगुणम। पहला अनुव्रत थुलाओ पाणी वायो वेरमणम त्रशी बेंदी तेंदी चोरिंदी पंचेंद्री जान के पहचान के संकल्प करके उसमें स्वसंबंधी शरीर के भीतर पीड़ाकारी सापराधी को छोड़ निरपराधी को आकुट की बुद्धि से हनने का पचकान। जावत जीवाय दुयम तियणम न करेमी न कारवेमी मनसा वैसा कैसा ऐसे पहले स्थूल प्राणतिपात वीरमण व्रत के पंचियारा पयाला जानी व न स्मैर व तंजा त्यालुम बंधे वहे छवि छे आई भारे भत्त पाण विछे जो मैं देव स्वयरो को तस्मिच्छामि दुगुणम। दूजानुर थुलाव मुसावयाव वेरुणम कन्नालिये गोवालिये भोमालिये नासावारो कूड़ सखीजे इत्यादि मोटा झूठ बोलने का पचकान। जावत जीवाय दुयम तियणम न करमी न कारवेमी मनसा वैसा कैसा एवं दूजा स्थूल मृषावाद वीरमण व्रत के पंचियारा जानी व न सुमैर व तंजा त्यालुम सहस पकाणे रहस्य पकाणे सदार मंत भय मोसो वैसे कूट ले करणे जो मैं देव स्वयरो को तस्मिच्छामि दुगुणम। तीजानुव्रत थुल्लाओ अदिना दानाओ वेरमणम खात खनकर गांठ खोलकर ताले पर कूंची लगाकर मार्ग में चलते हुए लूट कर पड़ी हुई धनियादि मोटी वस्तु जान कर लेना इत्यादि मोटा दत्तादान का पचकान। सगे संबंधी व्यापार संबंधी तथा पड़ी हुई निर्भ्रमी वस्तु के उपरांत दत्तादान का पचकान। जावत जीवाय दुयम तियणम न करेमी न कारवेमी मनसा वैसा कैसा एवं तीजा स्थूल अदत्तादान वीरमण व्रत के पंचियारा जानी व न समैर व तंजा त्यालुम तेनाहाड़ी तक्रपोगे विरुद्ध रजाई कमे कूड तुल्लु कुडमाणे तपडिरु वगवहारे जो मैं देव स्वयरो को तस्मिच्छामि दुगुणम। चौथानुव्रत थुल्लाओ मेहुना वेरमणम सदार संतोषिये अवशेष मेहुणी पचकामी जावत जीवाय देव देव संबंधी दुयम तियणम न करमी न कारमी मनसा वैसा कैसा तथा मनुष्य तीरन संबंधी एक व्यम एक व्यणम न करेमी कैसा एवं चौथा स्थूल स्वदार संतोष परदार विवर्जन रूप मैथुन वीरमण व्रत के पंचियारा जानी व न समैरी व तंजा त्यालोम इत्तरीय परिगह्या गमने अपरिगह्या गमने अनंग क्रीड़ा पर विवाह करणे काम भोग तिव्वाभिलाषे जो मे देव स्वयरो को तस्मिच्छामि दुगुणम। पांचवा अनुव्रत थुल्लाओ परिगाओ वेरमणम खेत वत्तु का यथा परिमाण हिरण सुन का यथा परिमाण धन्य दान का यथा परिमाण दोपत चौपत का यथा परिमाण कुए धातु का यथा परिमाण जो यथा परिमाण किया उसके उपरांत अपना करके परिग्रह रखने का पचकान। जावत जीवाय एक व्यमतियणम न करेमी मनसा वैसा कैसा एवं पांचवा स्थूल परिग्रह परिमाण व्रत के पंचियारा जाने व न स्मैरी व तंजा त्यालुम खेत वत्तु पम्माणैकमे हिरण सुन पम्माणैकमे धन धान पम्माणैकमे दोपत चौपत पम्माणैकमे कुए पम्माणैकमे जो मे देव स्वयरो कौ तस्मिच्छामि दुगुणम। छठा दिशव्रत उर्ल दिशे का यथा परिमाण अहो दिशे का यथा परिमाण तिरी दिशे का यथा परिमाण एवं जो यथा परिमाण किया उसके उपरांत स्वेच्छा पूर्वक काय से आगे जाकर 5 आश्रय सेवन का पचकान। जावत जीवाय एक व्यमतियणम न करेमी मनसा वैसा कैसा एवं छठे दिशी व्रत के पंचियारा जानी व न सुमैरी व तंजा त्यालुम उड दिशी पम्माणैकमे अहो दिशी पम्माणैकमे तिरी दिशी पम्माणैकमे खित्तवुड्डी सई अंतरद्दा जो मे देव स्वयरो कौ तस्मिच्छामि दुगुणम। सातवां व्रत उपभोग परिभोग भीम पचकाय माने उल्लणियावी दंतणवी फलवी अभंगणवी उवट्टणवी मज्जणवी वत्थवी विलेवणवी पुफ्फवी आभरणवी धूपवी पेजवी बखणवी ओदणवी सूपवी वेगयवी सागवी माहुरवी जीमणवी पाणीवी मुखवासवी वाहनवी उवाणवी सैणवी सचितवी दववी इन 26 बोलों का यथा परिमाण किया है। इसके उपरांत उपभोग परिभोग वस्तु को भोग निमित्त से भोगने का पचकान। जावत जीवाय एक व्यम तियणम न करेमी मनसा वैसा कैसा सातवा उपभोग परिभोग दुभे पणते तंजा भोयणाओ य कम्मो य भोयणाओ समनो वासिणम पंचियारा जाने व न समैरे व तंजा त्यालुम सचित आहारे सचित पटिबद्धाहारे अप्पोल्यो से बकण्या दुप्पोल्यो से बकण्या तुच्छो से बकण्या कम्मोयणम समनोवासिणम पन्नरस कम्मादानम जाने वयम न समैरम तंजा त्यालुम इंगाल कमे वण कमे साड़ी कमे बाड़ी कमे पोड़ी कमे दंत वाणिज्य लख वाणिज्य रस वाणिज्य केस वाणिज्य विश्व वाणिज्य जंत पीलन कमे नीलंचन कमे दवग्गी दावणिया सरदह तलाय शोषणिया आसीजन पोषणिया जो मे देव स्वयरो कौ तस्मिच्छामि दुगुणम। आठवां अनर्थदंड वीरमण व्रत चौवे अनर्थदंडे पणते तंजा अवजाना यरिये पमाई यरिये हिंसप्याणे पाव कमोवे एवं आठवां अनर्थदंड सेवन का पचकान जिसमें 8 आगार आएवा रायवा नायवा परिवारेवा देवेवा नागेवा जखेवा भूयेवा एतेम आगारेम अनथ जावत जीवाय दुयम तियणम न करेमी न कारवेमी मनसा वैसा कैसायम आठवां अनर्थदंड वीरमण व्रत के पंचियारा जानिवा न समैरिवा तंजा त्यालुम। कंदप्पे कुकुये मोहर्ये संजुताहि करणे उपभोग परिभोगाय जो मे देव स्वयरो कौ तस्मिच्छामि दुग्णम। नवमा सामिक व्रत साजम जोगम पच्छगामी जाओ नियमम पज्वासामी दुयम तियनम न करेमी न कारवेमी मनसा वैसा कैसा। ऐसी मेरी सद्धना प्रूपणा तो है। सामयिक का अवसर आए सामयिक करूँ तब फर्शना करके शुद्ध हूँ। एवं नवमे सामयिक व्रत के पंचियारा जानी व न समाई व तंजा त्यालो मन दुप्पणी हाणे वै दुप्पणी हाणे काय दुप्पणी हाणे सामयस स अकरणया सामयस अणवठ्यस करणया जो मे देव स्वयरो कहो तस्मिच्छामि दुग्णम। 10वां देशावकाशिक व्रत दिन प्रति प्रभात से प्रारंभ करके पूर्वाधिक 6 दिशाओं में जितनी भूमिका की मर्यादा रखी है उसके उपरांत आगे जाने का तथा दूसरों को भेजने का पचकान। जा बहुरतम पज्वासामी दुयम तियनम न करेमी न कारमी मनसा वैसा कैसा। जितनी भूमिका की हद रखी है उसमें जो द्रव्यादि की मर्यादा की है उसके उपरांत उपभोग परिभोग निमित्त से भोगने का पचकान। जा बहुरतम एक व्यम तियनम न करेमी मनसा वैसा कैसा। एवं 10वें देशावासिक व्रत के पंचयरा जानी व न समैरी व तंजा त्यालम आण वणपोगे पेस वणपोगे सद्दानुवाय रुवानुवाय बैया पुगल पखेवे जो मे देव स्वयरो कौ तस्मिच्छामि दुग्णम। 11वां प्रतिपूर्ण पोषव्रत असनम पानम खाइमम साइमम का पचकान अबम्ब सेवन का पचकान अमुक मणि सुवर्ण का पचकान माला वन्नंग विलेवण का पचकान सत्तम मूसलादिक सावध जोग सेवन का पचकान। जा बहुरतम पज्वासामी दुयम तियनम न करेमी न कारवेमी मनसा वैसा कैसा। ऐसी मेरी सद्धना प्ररूपणा तो है। पौषध का अवसर है पोषध करूँ तब फर्शना करके शुद्ध हूँ। एवं 11वें प्रतिपूर्ण पोषव्रत के पंचियारा जानी व न समैरी व तंजा त्यालो अप्पडिलहिय दुप्पडिलहिय सज्जा संथाराय अपमज्य दुपमज्य सज्जा संथाराय अप्पडिलहि दुप्पडिलहि उच्चार पासन भूमि अपमज्य दुपमज्य उच्चार पासन भूमि पोषस समम अननुपालनिया जो मे देव स्वयरो कौ तस्मिच्छामि दुग्णम। 12वां अतिथि संविभाग व्रत समणे निगंते फासु एस्निजनम असनम पानम खाइमम साइमम वत्थ पडिग कंबल पाय पुच्छणेनम पडिहार्य पीड फलग सेजा संथारायणम ओस भेषजनम पडिलाभे माने विहरामी। ऐसी मेरी सद्धना प्रूपणा तो है। साधु साध्वी का योग मिलने पर निर्दोष दान दूं तब शुद्ध हूँ। एवं 12वें अतिथि संविभाग व्रत के पंचियारा जानी व न समैरी व तंजा त्यालुम सचित निखेवणिया सचित पिहणिया कालैकम में परो वैसे मच्छरियाय जो मे देव स्वयरो कहो तस्मिच्छामि दुग्णम। पालथी लगाकर सुखासन से बैठे। अहबंते अपश्चिम मानत्यम सल्लेण जूसना आरणाय पोषशाला पूंजे पूंज कर उच्चार पासन भूमिका पड़ी लेकर गमना गमने पडिकम पडिकम के दर्भाधिक संथारा संथारे संथार के दर्भाधिक संथारा दुरु है दुरुह कर पूर्व तथा उत्तर दिशि सम्मुख पल्यंक आदि आसन से बैठे बैठ कर करियल संपरिगयम शीर्षा वत्तम मथये अंजलि कटु एम व्यासी नमोत्थनम अरियंतानम भगवंतानम जाव संपत्तानम। ऐसे अनंत सिद्ध भगवान को नमस्कार करके नमोत्थनम अरियंतानम भगवंतानम जाव संपा व्युकामणम जयवंते वर्तमान काल में महाविद्य क्षेत्र में विचरते हुए तीर्थंकर भगवान को नमस्कार करके अपने धर्माचार्य जी महाराज को नमस्कार करता हूँ। साधु प्रमुख चारों तीर्थ को क्षमा कर सर्वजीव राशि को क्षमा कर पहले जो व्रत आद रहे हैं उनमें जो अत्याचार दोष लगे हों वे सर्व आलोच के पडिकम के निंद के निश्चल्य होकर के सवम पाणे वयम पचकामी सम मूसा वयम पचकामी सम अदिना दानम पचकामी सवम मेहुनम पचकामी सम परिगम पचकामी सवम कोहम मानम जाव मिच्छा दर्शन सल्लम पचकामी सवम अकर्णिजम जोगम पचकामी जावज्जीवाय तिव्यम तियणम न करेमी न कारवेमी करंतम्पि अन्नम न समनु जानामी मनसा वैसा कायसा। ऐसे 18 पापस्थान पचकर सवम असनम पानम खाइमम साइमम चौवम प्यारम पचकामी जावज्जीवाय ऐसे चारों are पचकर जंप्यम इमम शरीरम इठम कंतम पियम मनुनम मनामम दिजम विशास्यम समयम अनुमयम बहुमयम भंड करंड समानम रयण करंडक भूयम मानम सियम मानम मुनम मानम कुआ मानम पियासा मानम वाला मानम चोरा मानम दंस मसगा मानम वायम पित्तियम कफियम संभीमम सन्निवायम विविहा रोगयंका परिसा वसगा फासा फुसंतु एवं पियणम चरमहिम उस्सास निस्सासहिम वोसिरामी तीकट्टू। ऐसे शरीर को वोसिरा कर कालम अनवकंक माने विहरामी। ऐसी मेरी सिद्धना परूपणा तो है फर्शना करूँ तब शुद्ध हूँ। ऐसे अपश्चिम मानत्यम सलेना जूसना आरणाय पंचियारा जाणेवा न समैरेवा तंजा त्यालुम इहलोगा संसपोगे परलोगा संसपोगे जीव्या संसपोगे मरणा संसपोगे काम भोगा संसपोगे जो मे देव स्वयरो कहो तस्मिच्छामि दुक्कडम। 18 पापस्थान आलम प्राणतिपात मृषावाद अदत्तादान मैथुन परिग्रह क्रोध मान माया लोभ राग द्वेष कलह अभ्याख्यान पेशून्य पर परिवाद रति अरति माया मृषावाद मिथ्या दर्शन शल्य। इन 18 पापस्थानों में से किसी का सेवन किया हो, सेवन कराया हो और सेवन करते हुए को भला जाना हो तो अनंत सिद्ध केवली भगवान की साक्षी से तस्मिच्छामि दुक्कडम। इच्छामि ठामि पडिकुम जो मे देवस्वयरो कौ कायो वायो माणस्यो उसतो मगो अकपो अकर्णिचो दुजाओ दुचिंत्यो अणायरो अनिच्छो असावग पाउगो नाणेतः दंसने चरिता चरिते सुये सामये तीणम गुत्तीणम चौणम कसायणम पंचणम मनुवयाणम तीणम गुणवयाणम चौणम शिखावयाणम बारस वियस सावग धम्मस जम खंड्यम जम विरयम तस्मिच्छामि दुगुणम तस्स धम्मस केवलीपणतस्स अब्बुटोमि आरणाय वीरोमि विरहणाय तिविहणम पडिकंतो वंदामि जिन 24। दो खमासनो उकड़ू आसन से विराजे। इच्छामि खमासमनो वंद्यो जामनि जाय निस्याय अनुजान में म्युगम निस्सहि अहो कायम काय संफासम खमनि जो भे केलम अपकेलंतानम बहु सुबणम भे दिवसो वैकंतो जता भे जवणी जमचम भे खामेमि खमासनो देवस्यम वैकमम आवस्याय पडिकमामि खमा समनानम देवस्याय आसायने तित्ति सनैराय जम किंची मिच्छाय मन दुकड़ाय वै दुकड़ाय काय दुकड़ाय कोहाय माणाय मायाय लोहाय सव कालियाय सव मिच्छोवराय सव धम्मय कमणाय आसायणाय जो मे देवस्वयरो कौ तस खमा समनो पडिकमामि निंदामि गर्यामि अप्पानंबो सिरामि। इच्छामि खमा समनो वंद्योम जानि जाय निस्याय अनुजान मे म्युगम निस्सेहि अहो कायम काय संफासम खमनि जो भे केलमो अपकेलंतानम बहु सुबणम भे दिवसो वैकंतो जत्ता भे जवणी जमचम भे खामेमि खमासनो देवस्यम वैकमम आवस्याय पडिकमामि खमा समनानम देवस्याय आसनाय तित्ति सनैराय जम किंचि मिच्छाय मन दुकड़ाय वै दुकड़ाय काय दुकड़ाय कोहाय माणाय मायाय लोहाय सव कालियाय सव मिच्छोवयाराय सव धम्मय कमणाय आसनाय जो मे देवस्वयरो कौ तस्स खमा समनो पडिकमामि निंदामि गर्यामि अप्पानम बोसरामि। 3 बार वंदना करें। तिखुत्तो आयायिणम पयायिणम करेमि वंदामि नमम सामि सकारेमि सम्मानेमि कल्याणम मंगलम देव्यम चेय्यम पज्वासामि मथेन वंदामि। तिकुत्तो आयाहिणम पयाहिणम करेमि वंदामि नमम सामि सकारेमि सम्मानेमि कल्याणम मंगलम देव्यम चेय्यम पज्वासामि मथेन वंदामि। तिकुत्तो आयाहिणम पयाहिणम करेमि वंदामि नमम सामि सकारेमि सम्मानेमि कल्याणम मंगलम देव्यम चेय्यम पज्वासामि मथेन वंदामि। भाव वंदना करने की आज्ञा है। दोनों घुटने जमीन पर लगाकर पंचांग नमाकर विराजें। प्रथम 7 अक्षर पढ़ूं 5 पढ़ूं चितलाय 7 7 9 अक्षरा पढ़त पाप टल जाय। नमो अर्यंताणं नमो सिद्धाणं नमो आयर्याणं नमो वजायाणं नमो लोए सव्वसाहूणं। ऐसो पंच नमोकारो सव्व पावपणासनो मंगलाणं च सव्वेसिं परमं हवै मंगलम। पहले पद श्री अरिंद भगवान महाराज जगन 20 तीर्थंकर जी उत्कृष्ट 160 तथा 170 देवादिदेव जी, उनमें वर्तमान काल में 20 वीरमान जी महाविद्य क्षेत्र में विचरते हैं। 1008 लक्षण के धरणहार 34 अतिशय 35 वाणी करके विराजमान 64 इंद्रों के वंदनीय 18 दोष रहित 12 गुण सहित अनंत ज्ञान अनंत दर्शन अनंत चारित्र अनंत बलवीर्य दिव्य ध्वनि भाव मंडल स्फटिक सिंहासन अशोक वृक्ष कुसुम वृष्टि देवदुंदुबी छत्र धरावे चमर बिजावे पुरुषाकार पराक्रम के धरणहार 2.5 दीप 15 क्षेत्र में विचरे जगन्य 2 करोड़ केवली उत्कृष्ट 9 करोड़ केवली केवल ज्ञान केवल दर्शन के धरणहार सर्वद्रव्य क्षेत्र काल भाव के जाननहार। नमो श्री अरिहंत कर मोका किया अंत हुआ सो केवलवंत करुणा भंडारी है अतिशय 34 धार 35 वाणी उचार समजावे नर नार पर उपकारी है शरीर सुंदर कार सुर जसो जलकार गुण है अनंत सार दोष परिहारी है कहते तिलोक रिख मन वच काया करी झुकी झुकी बारंबार वंदना हमारी है प्रभु झुकी झुकी बारंबार वंदना हमारी है। ऐसे श्री अरिंद भगवान महाराज दीन दयाल महाराज आपकी दिवस संबंधी कोई अविनय आशात न की हो तो हे अरिंद भगवान महाराज मेरा अपराध बारंबार क्षमा कीजिए। हाथ जोड़ मान मोड़ शीश नमाकर तिकुत्तो के पाठ से 1008 बार वंदन नमस्कार करता हूँ। तिकुत्तो आयाहिणम पयाहिणम करेमि वंदामि नमं स्वामी सकारेमि सम्मानेमि कल्याणम मंगलम देव्यम चेय्यम पज्वासामि मथेन वंदामि। आप मंगलिक हो उत्तमो हे स्वामिन हे नाथ आपका इस भव पर भव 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 में सदा काल शरण हो जाओ। दूसरे पद श्री सिद्ध भगवान महाराज 14 प्रकारे 15 भेदे अनंत सिद्ध हुए 8 कर्म खपाकर मोक्ष पहुंचे। तीर्थ सिद्धा अतीर्थ सिद्धा तीर्थंकर सिद्धा अतीर्थंकर सिद्धा स्वयं बुद्ध सिद्धा प्रत्येक बुद्ध सिद्धा बुद्ध बोधि सिद्धा स्त्रीलिंग सिद्धा पुरुषलिंग सिद्धा नपुंसक लिंग सिद्धा स्वलिंग सिद्धा अन्य लिंग सिद्धा ग्रस्त लिंग सिद्धा एक सिद्धा अनेक सिद्धा जहाँ जन्म नहीं जरा नहीं मरण नहीं भय नहीं रोग नहीं शोक नहीं दुख नहीं दारिद्र नहीं कर्म नहीं काया नहीं मोह नहीं माया नहीं चाकर नहीं ठाकर नहीं भूख नहीं तृषा नहीं ज्योत में ज्योत विराजमान सकल कार्य सिद्ध करके 14 प्रकारे 15 वेदे अनंत सिद्ध हुए हैं। 8 कर्म भुगवाकर मोक्ष पहुंचे। अनंत ज्ञान, अनंत दर्शन, अनंत सुख, क्षयिक सम्यक्त, अटल अवगाना, अमूर्तिक, अगुरुलघु, अनंत अकरणवीर्य, ये 8 गुण करके सहित हैं सवैया। सकल करम टाल वश कर लियो काल, मुगति में रैया माल आत्मा को तारी है। देखत सकल भाव हुआ है जगत राव, सदा ही क्षयिक भाव भजे अविकारी हैं। अचल अटल रूप आवे नहीं भवकूप, अनूप स्वरूप ऊप ऐसे सिद्धिधारी हैं। कहत हैं तिलोकरिक बताओ ए वास प्रभु, सदा ही उगंते सूर वंदना हमारी है। सदा ही सायंकाल वंदना हमारी है। ऐसे श्री सिद्ध भगवान महाराज, आपकी दिवस संबंधी कोई अविनय आश्रात न की हो तो हे सिद्ध भगवान, मेरा अपराध बारंबार क्षमा करिए। हाथ जोड़ मान मोड़ शीश नमाकर तिगुत्तो के पार से 1008 बार वंदन नमस्कार करता हूँ। तिगुत्तो आयाहिणम पयाहिणम करेमि वंदामि नमं स्वामी सकारेमि सम्मानेमि कल्याणम मंगलम देव्यम चेयम पज्वासामी मथेन वंदामि। आप मंगलिक हो, उत्तम हो, हे स्वामिन हे नाथ, आपका इस भव पर भव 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 में सदा काल शरण हो जो। तीसरे पर श्री आचार्य महाराज 36 गुण करके विराजमान, 5 महारत पाले, 5 आचार पाले, 5 इंद्रिय जीते, 4 कसाई टाले, 9 वार्ड से शुद्ध ब्रह्मचर्य पाले, 5 समिति, 3 गुप्ति शुद्ध हरादे, 36 गुण और 8 संपदा, आचार संपदा, श्रुत संपदा, शरीर संपदा, वचन संपदा, वासना संपदा, मति संपदा, प्रयोग मति संपदा, संग्रह परिज्ञा संपदा सहित हैं सवैया। गुण है 36 पुर धरत धर्म उर मारत करम कुर सुमति विचारी है। शुद्ध सो आचारवंत सुंदर है रूप कंत, भणिया सभी सिद्धांत वाचनी सुप्यारी है। अधिक मधुर वेण कोई नहीं लोपे केण, सकल जीवों का सेण कीरत अपारी है। कहते तिलोक रिख हितकारी देते सिख, ऐसे आचाराज जी को वंदना हमारी है। प्रभु ऐसे आचाराज जी को वंदना हमारी है। ऐसे श्री आचार्य महाराज, दीन दयाल महाराज, न्याय पक्षी, बद्रिक परिणामी, परम पूज्य, कल्पनी, अचित वस्तु के ग्रहणहार, सचित के त्यागी, वैरागी, महागुणी, गुणों के अनुरागी, सौभागी हैं। ऐसे श्री आचार्य महाराज, आपकी दिवस संबंधी अविनय आशात न की हो तो हे आचार्य महाराज, मेरा अपराध बारंबार क्षमा करिए। हाथ जोड़ मान मोड़ शीश नमाकर तिकुत्तो के पार से 1008 बार वंदन नमस्कार करता हूँ। तिकुत्तो आयाहिणम पयाहिणम करेमि वंदामि नमं स्वामी सकारेमि सम्मानेमि कल्याणम मंगलम देव्यम चेयम पज्वासई मथेन वंदामि। आप मंगलिको उत्तमो, हे स्वामिन हे नाथ, आपका इस भव पर भव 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 में सदा काल शरण हो जो। चौथे पर श्री उपाध्याय महाराज 25 गुण करके सहित हैं। 11 अंग, 12 उपांग, चरण सत्री, कन सत्री, इन 25 गुण करके सहित हैं। 11 अंग का पाठ अर्थ संपूर्ण जाने 14 पुर के पाठक और निम्नोक्त 32 सूत्र के जानकार हैं। 11 अंग आचारांग, सुएडांग, ठाणांग, समवायांग, विवापनते, ज्ञाता धर्मकथा, उवासक दशा, अंतकर दशा, अनुत्तरोवाई, प्रश्न निराकरण, विपाक सूत्र। 12 उपांग उववाई, रायपसेने, जीवाभिगम, पन्नवना, जम्बूदीवपनते, चंदपनति, सूरपनति, निर्यावलिया, कप्पवडंसिया, पुप्पिया, पुप्पचुलिया, वणिदशा, 4 मूल सूत्र, उत्तराध्ययन, 10वें कालिक, नंदी सूत्र, अनुयोग द्वार सूत्र, 4 छेद सूत्र, दशा श्रुत स्कंद, वृहत कल्प, व्यवहार सूत्र, निश्चित सूत्र और 32वां आवश्यक तथा अनेक ग्रंथों के जानकार। 7 नए निश्चय व्यवहार, 4 प्रमाण आदि, स्वमत तथा अन्य मत के जानकार। मनुष्य देवता कोई भी विवाद में जिनको छलने में समर्थ नहीं, जिन नहीं पर जिन सरीखे, केवली नहीं पर केवली सरीखे हैं सवैया। पढ़त 11 अंग कर मासू करे जंग, पाखंडी को मान भंग करण होशियारी है। चवदे पूरब धार जानत आगम सार, भवियन के सुख कार भ्रमता निवारी है। पढ़ावे भविक जन स्थिर कर देत मन, तप करी तावे तन ममता कुमारी है। कहते तिलोक रिख ज्ञान भानु पर तिख, ऐसे उपाध्याय जी को वंदना हमारी है। ऐसे उपाध्याय जी को वंदना हमारी है। ऐसे श्री उपाध्याय जी महाराज मिथ्यात्व रूपी अंधकार के मेटनहार, समकित रूपी उद्योग के करणहार, धर्म से डिगते प्राणी को स्थिर करे, सारे वारे धारे इत्यादि अनेक गुण करके सहित हैं। ऐसे श्री उपाध्याय जी महाराज, आपकी दिवस संबंधी अविनय आश्रात न की हो तो हे उपाध्याय जी महाराज, मेरा अपराध बारंबार क्षमा कीजिए। हाथ जोड़ मान मोड़ शीश नमाकर तिकुत्तो के पार से 1008 बार वंदन नमस्कार करता हूँ। तिकुत्तो आयाहिणम पयाहिणम करेमि वंदामि नमं स्वामी सकारेमि सम्मानेमि कल्याणम मंगलम देव्यम चेयम पज्वासामी मथेन वंदामि। आप मंगलिको उत्तमो, हे स्वामिन हे नाथ, आपका इस भव पर भव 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 में सदा काल शरण हो जो। पांचवें पद नमो लोय सवसानम 2.5 दीप 15 क्षेत्र रूपलोक में सर्व साधु जी महाराज जगन्य 2000 करोड़ उत्कृष्ट 9000 करोड़ जयवंता विचरे। 5 महारत पाले 5 इंद्रिय जीते 4 कसाय टाले। भाव सचे करण सचे जोग सचे क्षमावंत वैराग्यवंत मन समाधारणिया वय समाधारणिया काय समाधारणिया ज्ञान संपन्ना दर्शन संपन्ना चरित संपन्ना वेदनी समायासनिया मरणांतीय समायासनिया ऐसे 27 गुण करके सहित हैं। 5 आचार पाले 6 काय की रक्षा करे 7 कुव्यसन त्यागे 8 मत छोड़े 9 वाट से शुद्ध ब्रह्मचर्य पाले 10 प्रकारी अति धर्म धारे 12 भेदे तपस्या करे 17 भेदे संयम पाले 18 पाप को त्यागे 22 परिसर जीते 30 महामोनी कर्म निवारे 33 आशात ना टाले 34 अस जय टाले 42 दोष टालकर आहार पानी लेवे 47 दोष टालकर आहार पानी भोगे 52 अनाचार टाले तेड़िया आवे नहीं नेतिया जिमे नहीं सचित के त्यागी अचित के भोगी लोच करे नंगे पेट चले इत्यादि काय क्लेश करे और मोह ममता रहित हैं। सवैया आदरि संयम भार करणी करे अपार समिति गुपति धार विखता निवारी है जयणा करे छे काय सावध्यन बोले वाय बुजाई कसाय लाय किरिया भंडारी है ज्ञान भणे आठो याम लेवे भगवंत नाम धर्म को करे काम ममता कुमारी है कहते तिलोक रिख कर मा को टाले विक ऐसे मुनि राज जी को वंदना हमारी है ऐसे मुनिराज जी को वंदना हमारी है। ऐसे मुनिराज महाराज आपकी दिवस संबंधी अविनय आश्रांत को तो हे मुनिराज महाराज आप मेरा अपराध बारंबार क्षमा कीजिए। हाथ जोड़ मान मोड़ शीश नमाकर तिकुत्तों के पाठ से 1008 बार वंदन नमस्कार करते हैं। तिकुत्तो आयाहिणम पयाहिणम करेमि वंदामि नमम स्वामी सक्कारेमि सम्मानेमि कल्याणम मंगलम देव्यम चेय्यम पज्वासाई मथेन वंदामि। आप मंगली को उत्तमो हे स्वामिन हे नाथ आपका इस भव पर भव भव में सदा काल शरण हो जो। सुखासन से पालथी माकर बिराजसा। अनंत 24 जिन नमो सिद्ध अनंता क्रोड केवल ज्ञानी गणधरा वंदु बेकर जोड़ 2 करोड़ केवल धरा विहरमान जिन 20 सहस्र युगल कोड़ी नमु साधु नमो निषदीस धन साधु धन साधवी धन धन है जिन धर्म ये समर्या पातक जरे टूटे आठों कर्म अरियंत सिद्ध समरू सदा आचारज वजाय साधु सकल के चरण को बंधु शीश नमाय शासन नायक सुमरिये भगवंत वीर जिनन अलिय विघन दूरा हरे आपे परमानंद अंगुष्ठे अमृत बसे लब्धि तणा भंडार श्री गुरु गौतम सुमरिये वांछित फल दातार आयरिये उवजाये सीसे साहमिये कुलगणेय जेमे केई कसाया सवेति विहेण खामेमि सवस समण संगस भगवो अंजलिम करिय सीसे सवं खमावयिता खमामि सवस अहयंपि सवस जीवराशिस भावो दमनीय नियचितो सवं खमावयिता खमामि सवस अहयंपि। 2.5 दीप 15 क्षेत्र में श्राव श्राविका दान देवे शील पाले तपस्या करे शुभ भावना भावे समर करे सामयिक करे पोषत करे प्रतिउन करे 3 मनोरथ चिंतवे 14 नियम चितारे जीवादिक 9 पदार्थ जाने श्रावक के 21 गुण करके युक्त 1 व्रतधारी जा 12 व्रतधारी जो भगवान की आज्ञा में विचरे ऐसे बड़ों से हाथ जोड़ के पैर पड़ के क्षमा मांगता हूँ। आप क्षमा करें, क्षमा करने योग्य हैं और छोटों से समुच्चय कमाता हूँ। 7 लाख पृथ्वी का है, 7 लाख अप का है, 7 लाख तेऊ का है, 7 लाख वायु का है, 10 लाख प्रत्येक वनस्पति का है, 14 लाख साधारण वनस्पति का है, 2 लाख बेंद्री, 2 लाख तेंद्री, 2 लाख चौरेंद्री, 4 लाख देवता, 4 लाख नारकी, 4 लाख तिर्यंच पंचेंद्रिय, 14 लाख मनुष्य। ऐसे 4 गति 84 लाख जीव योनि में सूक्ष्म बादर पर्याप्त अपर्याप्त जीवों में से किसी जीव का हालते चालते उड़ते बैठते सोते जागते हनन किया हो, कराया हो, करते हो का अनुमोदन किया हो, छेदा हो, भेदा हो, किलाम न बजाई हो तो मन वचन काया करके 18,24,120 प्रकार से तस्मिच्छामि दुक्कडम खामेमि सौवे जीवा खमन्तु मे मिति मे सौव भुवेषु वेरं मज्जं न केणयि एवमहमालोय्यं निन्दिय गरहिय दुगञ्चियं समं तिविहेणं पडिकन्तो वन्दामि जिन 24 वन्दामि जिन 24। 18 पापस्थान आलों प्राणतिपात, मिषावाद, अदत्तादान, मैथुन, परिग्रह, क्रोध, मान, माया, लोभ, राग, द्वेष, कलह, अभ्याख्यान, पेशून्य, पर परिवाद, रति अरति, माया, मृषवाद, मिथ्या दर्शन शल्य, इन 18 पापस्थानों में से किसी का सेवन किया हो, कराया हो, करते हो को भला जाना हो तो अनंत सिद्ध केवली भगवान की साक्षी से तस्मिच्छामि दुक्कडम। चौथा आवश्यक समाप्त हुआ। 3 बार वंदना। तिकुत्तो आयाहिणम पयाहिणम करेमि वंदामि नमुंसामि सकारेमि सम्मानेमि कल्याणम मंगलम देव्यम चेय्यम पज्वासामि मथेन वंदामि। तिकुत्तो आयाहिणम पयाहिणम करेमि वंदामि नमुंसामि सकारेमि सम्मानेमि कल्याणम मंगलम देव्यम चेय्यम पज्वासामि मथेन वंदामि। तिकुत्तो आयाहिणम पयाहिणम करेमि वंदामि नमुंसामि सकारेमि सम्मानेमि कल्याणम मंगलम देव्यम चेय्यम पज्वासामि मथेन वंदामि। पांचवा कौसग आवश्यक की आज्ञा है। देवसी पाश्चित विश्वनतम करेमि कौसगम। नमो वर्यंताणम नमो सिद्धाणम नमो आर्याणम नमो वज्राणम नमो लोये सवसावणम ऐसो पंच नमोकारो सव पाव पणासनो मंगलाणम च सवेसिम पद्मम हवै मंगलम। करेमि भन्ते सामयम सावजम जोगम पचकामि जाव नियमम बज्वासामि दुयंत्ययनम न करेमि न कार्वेमि मनसा वैसा कैसा तस भन्ते पडिकमामि निंदामि गर्यामि अपाणम बोसरामि। इच्छामि ठामि कौसगम जो मे देव स्वयरो कहो कायो वायो मानस्यो उसुतो उमगो अकपो अकर्णिजो दुजाओ दुचिंत्यो अणायारो अनिच्छयो असावग पावगो नाणेतः दंसने चरिता चरिते सुये सामये तीर्णम गुत्तीर्णम चौनम कसायनम पंचनम मनुवयानम तीर्णम गुणवयानम चौनम शिखावयानम बारस वियस सावगदमस जम खंड्यम जम विरयम तस्मिच्छामि दुग्णम। तस्स उत्तरीकरणेनं पायश्चित्तकरणेनं विसोहीकरणेनं विसलीकरणेनं पावनं कम्माणं निगयनठायठामि कौसगम। अनत्थ उसस्यणं निसस्यणं खास्यणं छियणं जम्भायणं उड्डयणं वायुनिसज्ञणं भमलिये पित्तमुचाय सुहुमें अंग संचालें सुमें खेल संचालें सुमें डिठि संचालें एवमय एहिम आगारेम अभोगो अविरायो हुज्जमे कौसगो जावरिंताणं भगवंताणं नमोकारणं न परिमि तावकायं ठाणेनं मोणेनं जाणेनं। राइसी देवसी प्रतिक्रमण में 4 लोगस का, पक्षी में 8 लोगस का, चौमासी में 12 लोगस का, संवत्सरिक प्रतिक्रमण में 20 लोगस का कौसक करें। अप्पाणम वो सिरामिम लोगस उज्जो योगरे धम्मतित्थ यरे जिने अरियंते कित्त इसम चौवीसम भी केवली उसभ मजियम च वंदे संभवम अभिनंदनम च सुमं च पौमपहम सुपासम जीर्णम च चंदपहम वंदे सुवयं च पुफदंतं सियल सिज्जंस वासुपुजं च विमलमनंतं च जीर्णं धम्मं शांतिं च वंदामि। कुंतुमरं च मल्लिं वंदे मुनिस्वयं नमि जीर्णं च वंदामि। रिठनेमिं पासं तवद्दमानं च एवमय अभिथुवा विहूय रयमला पहिण जर्मणा चौवीसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वंदे मह्या जे ए लोकसोत्तमा सिद्धा आरुग्य भोहिलाभं समाहिवरमुत्तमं दिन्तु चंदे शून्यं मल्यरा ऐचे सुअयं पयासैरा सागर गंभीरा सिद्धा सिद्धि मम संतो। लोगस उज्जो योगरे धम्मतित्थ यरे जिने अरियंते कित्त इसम चौवीसम भी केवली उसभ मजियम च वंदे संभवम अभिनंदनम च सुमं च पौमपहम सुपासम जीर्णम च चंदपहम वंदे सुवयं च पुफदंतं सियल सिज्जंस वासुपुजं च विमलमनंतं च जीर्णं धम्मं शांतिं च वंदामि। कुंतुमरं च मल्लिं वंदे मुनिस्वयं नमि जीर्णं च वंदामि। रिठनेमिं पासं तवद्दमानं च एवमय अभिथुवा विहूय रयमला पहिण जर्मणा चौवीसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वंदे मह्या जे ए लोकसोत्तमा सिद्धा आरुग्य भोहिलाभं समाहिवरमुत्तमं दिन्तु चंदे शून्यं मल्यरा ऐचे सुअयं पयासैरा सागर गंभीरा सिद्धा सिद्धि मम संतो। लोगस उज्जो योगरे धम्मतित्थ यरे जिने अरियंते कित्त इसम चौवीसम भी केवली उसभ मजियम च वंदे संभवम अभिनंदनम च सुमं च पौमपहम सुपासम जीर्णम च चंदपहम वंदे सुवयं च पुफदंतं सियल सिज्जंस वासुपुजं च विमलमनंतं च जीर्णं धम्मं शांतिं च वंदामि। कुंतुमरं च मल्लिं वंदे मुनिस्वयं नमि जीर्णं च वंदामि। रिठनेमिं पासं तवद्दमानं च एवमय अभिथुवा विहूय रयमला पहिण जर्मणा चौवीसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वंदे मह्या जे ए लोकसोत्तमा सिद्धा आरुग्य भोहिलाभं समाहिवरमुत्तमं दिन्तु चंदे शून्यं मल्यरा ऐचे सुअयं पयासैरा सागर गंभीरा सिद्धा सिद्धि मम संतो। लोगस उज्जो योगरे धम्मतित्थ यरे जिने अरियंते कित्त इसम चौवीसम भी केवली उसभ मजियम च वंदे संभवम अभिनंदनम च सुमं च पौमपहम सुपासम जीर्णम च चंदपहम वंदे सुवयं च पुफदंतं सियल सिज्जंस वासुपुजं च विमलमनंतं च जीर्णं धम्मं शांतिं च वंदामि। कुंतुमरं च मल्लिं वंदे मुनिस्वयं नमि जीर्णं च वंदामि। रिठनेमिं पासं तवद्दमानं च एवमय अभिथुवा विहूय रयमला पहिण जर्मणा चौवीसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वंदे मह्या जे ए लोकसोत्तमा सिद्धा आरुग्य भोहिलाभं समाहिवरमुत्तमं दिन्तु चंदे शून्यं मल्यरा ऐचे सुअयं पयासैरा सागर गंभीरा सिद्धा सिद्धि मम संतो। लोगस उज्जो योगरे धम्मतित्थ यरे जिने अरियंते कित्त इसम चौवीसम भी केवली उसभ मजियम च वंदे संभवम अभिनंदनम च सुमं च। पौमपहं सुपासं जीर्णं च चन्दपहं वन्दे सुवें च पुफ्फदन्तं सियल सिज्जंस वासुपुजं च विमलमनन्तं च जीर्णं धम्मं शान्तिं च वन्दामि कुन्तुमरं च मल्लिं वन्दे मुनिस्वयं नमिजिणं च वन्दामि रिठनेमिं पासं तवद्यमानं च एवमय अभिथुवा विहूय रयमलापहीण जर्मणा चौविसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वन्दे मह्या जे ए लोकसोत्तमा सिद्धा आरुग्य भोहिलाभं समाहिवरमुत्तमं दिन्तु चन्दे शून्यं मल्यरा ऐचेषु अयं पयासैरा सागरवर गंभीरा सिद्धा सिद्धि मम सन्तो लोगस्स उज्जोयोग्रे धम्मतित्थ यरे जिणे अर्यन्ते कित्त इसं चौविसंपि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमं च पौमपहं सुपासं जीर्णं च चन्दपहं वन्दे सुवें च पुफ्फदन्तं सियल सिज्जंस वासुपुजं च विमलमनन्तं च जीर्णं धम्मं शान्तिं च वन्दामि कुन्तुमरं च मल्लिं वन्दे मुनिस्वयं नमिजिणं च वन्दामि रिठनेमिं पासं तवद्यमानं च एवमय अभिथुवा विहूय रयमलापहीण जर्मणा चौविसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वन्दे मह्या जे ए लोकसोत्तमा सिद्धा आरुग्य भोहिलाभं समाहिवरमुत्तमं दिन्तु चन्दे शून्यं मल्यरा ऐचेषु अयं पयासैरा सागरवर गंभीरा सिद्धा सिद्धि मम सन्तो लोगस्स उज्जोयोग्रे धम्मतित्थ यरे जिणे अर्यन्ते कित्त इसं चौविसंपि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमं च पौमपहं सुपासं जीर्णं च चन्दपहं वन्दे सुवें च पुफ्फदन्तं सियल सिज्जंस वासुपुजं च विमलमनन्तं च जीर्णं धम्मं शान्तिं च वन्दामि कुन्तुमरं च मल्लिं वन्दे मुनिस्वयं नमिजिणं च वन्दामि रिठनेमिं पासं तवद्यमानं च एवमय अभिथुवा विहूय रयमलापहीण जर्मणा चौविसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वन्दे मह्या जे ए लोकसोत्तमा सिद्धा आरुग्य भोहिलाभं समाहिवरमुत्तमं दिन्तु चन्दे शून्यं मल्यरा ऐचेषु अयं पयासैरा सागरवर गंभीरा सिद्धा सिद्धि मम सन्तो लोगस्स उज्जोयोग्रे धम्मतित्थ यरे जिणे अर्यन्ते कित्त इसं चौविसंपि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमं च पौमपहं सुपासं जीर्णं च चन्दपहं वन्दे सुवें च पुफ्फदन्तं सियल सिज्जंस वासुपुजं च विमलमनन्तं च जीर्णं धम्मं शान्तिं च वन्दामि कुन्तुमरं च मल्लिं वन्दे मुनिस्वयं नमिजिणं च वन्दामि रिठनेमिं पासं तवद्यमानं च एवमय अभिथुवा विहूय रयमलापहीण जर्मणा चौविसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वन्दे मह्या जे ए लोकसोत्तमा सिद्धा आरुग्य भोहिलाभं समाहिवरमुत्तमं दिन्तु चन्दे शून्यं मल्यरा ऐचेषु अयं पयासैरा सागरवर गंभीरा सिद्धा सिद्धि मम सन्तो लोगस्स उज्जोयोग्रे धम्मतित्थ यरे जिणे अर्यन्ते कित्त इसं चौविसंपि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमं च पौमपहं सुपासं जीर्णं च चन्दपहं वन्दे सुवें च पुफ्फदन्तं सियल सिज्जंस वासुपुजं च विमलमनन्तं च जीर्णं धम्मं शान्तिं च वन्दामि कुन्तुमरं च मल्लिं वन्दे मुनिस्वयं नमिजिणं च वन्दामि रिठनेमिं पासं तवद्यमानं च एवमय अभिथुवा विहूय रयमलापहीण जर्मणा चौविसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वन्दे मह्या जे ए लोकसोत्तमा सिद्धा आरुग्य भोहिलाभं समाहिवरमुत्तमं दिन्तु चन्दे शून्यं मल्यरा ऐचेषु अयं पयासैरा सागरवर गंभीरा सिद्धा सिद्धि मम सन्तो लोगस्स उज्जोयोग्रे धम्मतित्थ यरे जिणे अर्यन्ते कित्त इसं चौविसंपि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमं च पौमपहं सुपासं जीर्णं च चन्दपहं वन्दे सुवें च पुफ्फदन्तं सियल सिज्जंस वासुपुजं च विमलमनन्तं च जीर्णं धम्मं शान्तिं च वन्दामि कुन्तुमरं च मल्लिं वन्दे मुनिस्वयं नमिजिणं च वन्दामि रिठनेमिं पासं तवद्यमानं च एवमय अभिथुवा विहूय रयमलापहीण जर्मणा चौविसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वन्दे मह्या जे ए लोकसोत्तमा सिद्धा आरुग्य भोहिलाभं समाहिवरमुत्तमं दिन्तु चन्दे शून्यं मल्यरा ऐचेषु अयं पयासैरा सागरवर गंभीरा सिद्धा सिद्धि मम सन्तो लोगस्स उज्जोयोग्रे धम्मतित्थ यरे जिणे अर्यन्ते कित्त इसं चौविसंपि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमं च पौमपहं सुपासं जीर्णं च चन्दपहं वन्दे सुवें च पुफ्फदन्तं सियल सिज्जंस वासुपुजं च विमलमनन्तं च जीर्णं धम्मं शान्तिं च वन्दामि कुन्तुमरं च मल्लिं वन्दे मुनिस्वयं नमिजिणं च वन्दामि रिठनेमिं पासं तवद्यमानं च एवमय अभिथुवा विहूय रयमलापहीण जर्मणा चौविसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वन्दे मह्या जे ए लोकसोत्तमा सिद्धा आरुग्य भोहिलाभं समाहिवरमुत्तमं दिन्तु चन्दे शून्यं मल्यरा ऐचेषु अयं पयासैरा सागरवर गंभीरा सिद्धा सिद्धि मम सन्तो लोगस्स उज्जोयोग्रे धम्मतित्थ यरे जिणे अर्यन्ते कित्त इसं चौविसंपि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमं च। पौमपहं सुपासं जीर्णं च चन्दपहं वन्दे सुवें च पुफ्फदन्तं सियल सिज्जंस वासुपुजं च विमलमनन्तं च जीर्णं धम्मं शान्तिं च वन्दामि कुन्तुमरं च मल्लिं वन्दे मुनिस्वयं नमि जीर्णं च वन्दामि रिठ्ठनेमिं पासं तवद्यमानं च एवमय अभिथुवा विहूय रयमला पहिण जर्मणा चौविसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वन्दे मह्या जे ए लोकसोत्तमा सिद्धा आरुग्य भोहिलाभं समाहिवरमुत्तमं दिन्तु चन्दे शून्यं मल्यरा ऐचेषु अय्यं पयासैरा सागरवर गंभीरा सिद्धा सिद्धि मम सन्तो लोगस्स उज्जोयोग्रे धम्मतित्थ यरे जिणे अर्यन्ते कित्त इसं चौविसंपि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमं च पौमपहं सुपासं जीर्णं च चन्दपहं वन्दे सुवें च पुफ्फदन्तं सियल सिज्जंस वासुपुजं च विमलमनन्तं च जीर्णं धम्मं शान्तिं च वन्दामि कुन्तुमरं च मल्लिं वन्दे मुनिस्वयं नमि जीर्णं च वन्दामि रिठ्ठनेमिं पासं तवद्यमानं च एवमय अभिथुवा विहूय रयमला पहिण जर्मणा चौविसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वन्दे मह्या जे ए लोकसोत्तमा सिद्धा आरुग्य भोहिलाभं समाहिवरमुत्तमं दिन्तु चन्दे शून्यं मल्यरा ऐचेषु अय्यं पयासैरा सागरवर गंभीरा सिद्धा सिद्धि मम सन्तो लोगस्स उज्जोयोग्रे धम्मतित्थ यरे जिणे अर्यन्ते कित्त इसं चौविसंपि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमं च पौमपहं सुपासं जीर्णं च चन्दपहं वन्दे सुवें च पुफ्फदन्तं सियल सिज्जंस वासुपुजं च विमलमनन्तं च जीर्णं धम्मं शान्तिं च वन्दामि कुन्तुमरं च मल्लिं वन्दे मुनिस्वयं नमि जीर्णं च वन्दामि रिठ्ठनेमिं पासं तवद्यमानं च एवमय अभिथुवा विहूय रयमला पहिण जर्मणा चौविसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वन्दे मह्या जे ए लोकसोत्तमा सिद्धा आरुग्य भोहिलाभं समाहिवरमुत्तमं दिन्तु चन्दे शून्यं मल्यरा ऐचेषु अय्यं पयासैरा सागरवर गंभीरा सिद्धा सिद्धि मम सन्तो लोगस्स उज्जोयोग्रे धम्मतित्थ यरे जिणे अर्यन्ते कित्त इसं चौविसंपि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमं च पौमपहं सुपासं जीर्णं च चन्दपहं वन्दे सुवें च पुफ्फदन्तं सियल सिज्जंस वासुपुजं च विमलमनन्तं च जीर्णं धम्मं शान्तिं च वन्दामि कुन्तुमरं च मल्लिं वन्दे मुनिस्वयं नमि जीर्णं च वन्दामि रिठ्ठनेमिं पासं तवद्यमानं च एवमय अभिथुवा विहूय रयमला पहिण जर्मणा चौविसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वन्दे मह्या जे ए लोकसोत्तमा सिद्धा आरुग्य भोहिलाभं समाहिवरमुत्तमं दिन्तु चन्दे शून्यं मल्यरा ऐचेषु अय्यं पयासैरा सागरवर गंभीरा सिद्धा सिद्धि मम सन्तो लोगस्स उज्जोयोग्रे धम्मतित्थ यरे जिणे अर्यन्ते कित्त इसं चौविसंपि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमं च पौमपहं सुपासं जीर्णं च चन्दपहं वन्दे सुवें च पुफ्फदन्तं सियल सिज्जंस वासुपुजं च विमलमनन्तं च जीर्णं धम्मं शान्तिं च वन्दामि कुन्तुमरं च मल्लिं वन्दे मुनिस्वयं नमि जीर्णं च वन्दामि रिठ्ठनेमिं पासं तवद्यमानं च एवमय अभिथुवा विहूय रयमला पहिण जर्मणा चौविसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वन्दे मह्या जे ए लोकसोत्तमा सिद्धा आरुग्य भोहिलाभं समाहिवरमुत्तमं दिन्तु चन्दे शून्यं मल्यरा ऐचेषु अय्यं पयासैरा सागरवर गंभीरा सिद्धा सिद्धि मम सन्तो उज्जोग्रे धम्मतित्थ यरे जिणे अर्यन्ते कित्त इसं चौविसंपि केवली उसभमजियं च वन्दे सम्भवमभिनन्दनं च सुमं च पौमपं सुपासं जीर्णं च चन्दपं वन्दे सुवें च पुपदन्तं सियल सिजंस वासुपुजं च विमलमनन्तं च जीर्णं धम्मं शान्तिं च वन्दामि कुन्तुमरं च मल्लिं वन्दे मुनिस्वयं नमि जीर्णं च वन्दामि रिठ्ठनेमिं पासं तवद्यमानं च एवमय अभित्वा विहूय रयमला पहिण जर्मर्णा चौविसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वन्दे मय्या जे लोकसोत्तमा सिद्धा आरुग्य भोहिलाभं समाहिवरम् उत्तमं दिन्तु चन्दे शून्यं मल्यरायि च स्वयं पयासैरा सागरवर गंभीरा सिद्धा सिद्धि मम सन्तु लोगस्सौज्योग्रे धम्मतित्थय रजने अर्यन्ते कितैसं चौविसंपि केवली उसभमजिं च वन्दे सम्भवमभिनन्दनं च सुमं च पौमपं सुपासं जीर्णं च चन्दपं वन्दे सुयं च पुफदन्तं सियल सिजंस वासुपुजं च विमलमनन्तं च जीर्णं धम्मं शान्तिं च वन्दामि कुन्तुमरं च मल्लिं वन्दे मुनिस्वयं नमि जीर्णं च वन्दामि रिठ्ठनेमिं पासं तवद्यमानं च एवमय अभित्वा विहूय रायमला पहिण जर्मरणा चौविसंपि जिन्वरा तिथ्यरामे पश्यन्तु कित्तीय वन्दे मय्या जे लोकसोत्तमा सिद्ध आरुग्य भोहिलाभं समाहिवरमुत्तमं दिन्तु चन्दे शून्यं मल्यरायि चेषु अयं पयासैरा सागर वर्गम्भीरा सिद्धा सिद्धि मम दिशन्तु लोगस्सौजोग्रे धम्मतित्थ यरजिणे अर्यन्ते कित्तैसं चौविसंपि केवली उसभमजिं च वन्दे सम्भवमभिनन्दनं च सुमं च पौमपहं सुपासं जीर्णं च चन्दपहं वन्दे सुवें च पुपदन्तं सियल सिजंस वासुपुजं च विमलमनन्तं च जीर्णं धम्मं शान्तिं च वन्दामि। कुन्थुमरं च मल्लिं वन्दे मुनिस्वयं नमिजिनं च वन्दामि रिठनमिं पासं त वद्धमानं च। एवं मयभित्वा विहूय रायमला पहिण जर्मरणा चौवीसंपि जिनवरा तिथ्यना मे पश्यन्तु। कित्तीय वन्द्य मय्या जे लोकसोत्तमा सिद्धा आरोग्य बोहिलाभं समाहिवर मुत्तमं दिन्तु। चन्देषु निम्मलरा ऐचेषु अयं पयासेरा सागरवर गंभीरा सिद्धा सिद्धि मम दिसन्तु। लोकसौज्योग्रे दम्मतिथ एरजिणे अरियन्ते कित्तैसं चौवीसंपि केवली उसभमजिं च वन्दे संभवम् अभिनन्दनं च सुमं च पौमपं सुपासं जिनं च चन्दपहं वन्दे सुवयं च पुपदन्तं सियलसिजं च वासुपुजं च विमलमनन्तं च जीर्णं धम्मं शान्तिं च वन्दामि। कुन्तुमरं च मल्लिं वन्दे मुनिस्वयं नमिजिनं च वन्दामि रिठिनेमिं पासं तवद्धमानं च। एवं मयभित्वा विहूय रायमला पहिण जर्मरणा चौवीसंपि जिनवरा तिथिरामे पश्यन्तु। कित्ते वन्दे मय्या जय लोकसोत्तमा सिद्धा आरोग्य बोहिलाभं समाहिवरमुत्तमं दिन्तु। चन्देषु निम्मलिरायचेषु अयं पयासैरा सागरवर गंभीरा सिद्धा सिद्धि मम दिसन्तु। नमो अरिहंताणं कहकर ध्यान पालें। काउसग में आर्त ध्यान, रुद्र ध्यान ध्याय हो, धर्म ध्यान, शुक्ल ध्यान न ध्याय हो। काउसग में मन वचन और काया चलित हुआ हो तो तस्मै छामि दुगुणम। लोकस्य उज्जयोग्रे धम्मतिथ एरजिणे अरियन्ते कित्तैसं चौवीसंपि केवली उसभ मजिं च वन्दे संभवम् अभिनन्दनं च सुमिं च पौमपहं सुपासं जीर्णं च चन्दपहं वन्दे सुवयं च पुपदन्तं सियलसिजं च वासुपुजं च विमलमनन्तं च जीर्णं दमं शान्तिं च वन्दामि। कुन्थुमरं च मल्लिं वन्दे मुनिस्वयं नमिजिनं च वन्दामि रिठिनेमिं पासं तवद्धमानं च। एवं मे अभित्वा विहूय रायमला पहिण जर्मना चौवीसंपि जिनवरा तिथ्यना मे पश्यन्तु। कित्तीय वन्दे मह्या जे लोकसोत्तमा सिद्धा आरोग्य बोहिलाभं समाहिवर मुत्तमं निन्तु। चन्देषु निम्मलेरा ऐचेषु अयं पयासेरा सागरवर गंभीरा सिद्धा सिद्धि मम दिसन्तु। दोनों घुटने उकड़ू करके विराजें, दो खमास दिरा में। इच्छामि खमासमनो वन्द्युं जावनिज्याय निस्याय अनुजानामि निस्य हि अहो कायं काय संपासं खमनिजो भे किलमो अपकेलंतानं बहु सुबणं भे दिवसो वैकंतो जता भे जवणी जमचम भे खामेमि खमासमनो देवसं वैकमम आवश्याय पडिकमामि खमासमनानं देवस्याय आसायनाय तिथि सनराय जम किंची मिच्छाय मन दुकडाय वै दुकडाय काय दुकडाय कुहाय माणाय मायाय लोहाय सव कालिया सव मिच्छो अयाराय सव धमय कमणाय आसायनाय जो मे देवस्वय्यारो कहो तस खमासमनो पडे कमामि निंदामि गर्यामि अपान भोसिरामि। इच्छामि खमासमनो वन्द्युं जावनिज्याय निस्याय अनुजानामि युगं निस्य हि अहो कायं काय संपासं खमनिजो भे किलमो अपकिलंतानं बहु सुबण भे दिवसो वैकंतो जत्ता भे जवणी जमचम भे खामेमि खमासनो देव संवैकमम आवश्य पडिकमामि खमा समनानं देव से आसनय तिथि सनयराय जम किंची मिच्छाय मन दुकडाय वै दुकडाय काय दुकडाय कोहाय माणाय मायाय लोहाय सव कालियाय सव मिछोवैराय सव धम्मय कमणाय आसायणाय जो मे देव स्वयरो कहो तस खमा समनो पडिकमामि निंदामि गर्यामि अपाणम भोसिरामि। पांचवा आवश्यक समाप्त हुआ। 3 बार वंदना करें। तिकुत्तो आयाहिणं पयाहिणं करेमि वंदामि नमं सामि सक्कारेमि सम्मानेमि कल्याणं मंगलं देव्यं चेय्यं पज्वासामि मथेन वंदामि। तिकुत्तो आयाहिणं पयाहिणं करेमि वंदामि नमं सामि सक्कारेमि सम्मानेमि कल्याणं मंगलं देव्यं चेय्यं पज्वासामि मथेन वंदामि। तिकुत्तो आयाहिणं पयाहिणं करेमि वंदामि नमं सामि सक्कारेमि सम्मानेमि कल्याणं मंगलं देव्यं चेय्यं पज्वासामि मथेन वंदामि। छठे पचकान अवश्य किया गया है। पचकान लिराओ। घंटी सिम मोठी सिम नुकार सिम पोर सिम साड पोर सिम आप आपकी धारणा प्रमाणे तिवेम्पी चौम्प्यारम असनम पाणम खाइमम साइमम अनंतामग्नम सहसागरम महत्रागरम सवसमय वत्यागणम भो श्रे भो श्रे। प्रतिक्रमण अविधि से किया हो, सूत्र विपरीत किया हो तथा पहला सामयिक, दूसरा 24, तीसरी वंदना, चौथा प्रतिक्रमण, पांचवा कौशक, छठा पचकान, इन 6 आवश्यकों में जानते अजानते जो कोई अतिचार दोष लगा हो, पाठ उच्चारण करते काना मात्रा अनुसार पद अक्षर न्यूनाधिक आगे पीछे का हो तो तस्मिच्छामि दुगुणम। मिथ्यात्व का प्रतिक्रमण, अव्रत का प्रतिक्रमण, प्रमाद का प्रतिक्रमण, कषाय का प्रतिक्रमण, अशुभ योग का प्रतिक्रमण, इन 5 प्रतिक्रमणों में से कोई प्रतिक्रमण न किया हो तथा चलते फिरते उठते बैठते पढ़ते जानते अजानते ज्ञान दर्शन चारित्र तप संबंधी कोई अतिचार दोष लगा हो तो तस्मिच्छामि दुगुणम। गए काल का प्रतिक्रमण, वर्तमान काल की सामयिक और आगामी काल का पच्चकान, इनमें जो कोई अतिक्रम व्यतिक्रम अतिचार अनाचार जानते अजानते मन वचन काय से दोष लगा हो तो तस्मिच्छामि दुगुणम। सम संवेग निर्वेद अनुकंपा और आस्था, ये 5 व्यवहार सम्मत के लक्षण हैं। इनको मैं धारण करता हूँ। देवर्यंत गुरु निर्ग्रंथ केवली भाषित दयामय धर्म, यह 3 तत्व सार हैं तथा संसार असार है। हे अरिंद भगवान, आपका बताया मार्ग सच्चम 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 थवत हुई मंगलम। बायां घुटना ऊंचा करके विराजे। नमो थुणमर्यन्तानं भगवन्तानं ऐगराणं तिथ्यराणं स्वयं संबुद्धानं पुरुषोत्तमानं पुरुषानं पुरीश्वर पुनर्यानं पुरीश्वर गन्धात्यनं लोकोत्तमानं लोकनानं लोकयानं लोकपैवानं लोकपज्वग्राणं अभयदयानं चक्षुदयानं मग्गदयानं शरणदयानं जीवदयानं बोहिदयानं धम्मदयानं धम्मदेशानं धम्मनायगानं धम्मसारिणं धम्मवरचौरन्त चक्कवटिनं दिवोत्तानं शरणगपीठानं अपडिहाय वर्णानं दंसंधरणं वियटचौमनं जिनानं जावयानं तिन्नानं तार्यानं बुद्धानं बोहयानं मुत्तानं मोयगानं सव्वनूनं सवदर्शिनं शिवमैलमरुवमनन्तमखय मौवाबह म पुनरावृत्ति सिद्धिगै नाम देठानं संपत्तानं नमो जिनानं जियवयानं नमो तुणमर्यन्तानं भगवन्तानं ऐगरणं तिथ्यरणं स्वयं संबुद्धानं पुरुषोत्तमानं पुरुषानं पुरीश्वर पुंडर्याणं पुरीश्वर गन्धातीनं लोकोत्तमानं लोकनाहनं लोकयानं लोकपैवानं लोकपज्जोगरणं अभयदयानं चक्षुदयानं मग्गदयानं शरणदयानं जीवदयानं बोहिदयानं धम्मदयानं धम्मदेशानं धम्मनायगानं धम्मसारिणं धम्मवरचौरन्त चक्रवटिनं दिवोत्तानं शरणगपीठानं अपडिहयवर्णानं दंसंधरणं वियटसोमनं जिनानं जावयानं तिन्नानं तार्यानं बुद्धानं बोहयानं मुत्तानं मोयगानं सव्वनुनं सवदर्शिनं शिवमैलमरुवमनन्तमखय मौवाबह म पुनरावृत्ति सिद्धिगी नाम देठानं संपाव्युकामणं नमो जिनानं जीवयानम। विराजित मुनि महाराज को अथवा नहीं हो तो सिमंदर स्वामी जी या धर्म गुरु महाराज को तिकुतों के पाठ से 3 बार सामूहिक वंदना करें। तिखुतो आयाहीनं पयाहीनं करेमि वन्दामि नमंसामि सक्कारेमि सम्मानेमि कल्याणं मंगलं देव्यं चेयं पज्वासामि मथेन वन्दामि। तिखुतो आयाहीनं पयाहीनं करेमि वन्दामि नमंसामि सक्कारेमि सम्मानेमि कल्याणं मंगलं देव्यं चेयं पज्वासामि मथेन वन्दामि। तिखुतो आयाहीनं पयाहीनं करेमि वन्दामि नमंसामि सक्कारेमि सम्मानेमि कल्याणं मंगलं देव्यं चेयं पज्वासामि मथेन वन्दामि। सभी विद्यमान श्रावकों से खमत कामना करें। वंदन श्री गुरुराज को खमाऊं संग समाज को। वंदन श्री गुरुराज को खमाऊं संग समाज को। गुरु गौतम अणगार महान तपस्वी संत गुणों की खान। गुरु गौतम अणगार महान तपस्वी संत गुणों की खान। मन वच तन कर आपको खमाऊं संग समाज को। मन वच तन कर आपको खमाऊं संग समाज को। आप हो तारण तिरण जहाज कोटि कोटि वंदन गुरुराज। आप हो तारण तिरण जहाज कोटि कोटि वंदन गुरुराज। माफ करें अपराध को खमाऊं संग समाज को। माफ करें अपराध को खमाऊं संग समाज को। दूर हो दैनिक दुष्कर्म जमे हृदय में जिनवर धर्म। दूर हो दैनिक दुष्कर्म जमे हृदय में जिनवर धर्म। पावे जिससे मोक्ष को खमाऊं संग समाज को। पावे जिससे मोक्ष को खमाऊं संग समाज को। वंदन श्री गुरुराज को खमाऊं संग समाज को। वंदन श्री गुरुराज ने खमाऊं सारा साथ ने। सामूहिक रूप में 24 बोलें। श्री आदि जिनंदम समरस कंदम अजित जिनंदम भज प्राणी संभव जगत्राता शिव मगदाता दो सुख साता हित आणी। अभिनंदन देवा सुमति सुसेवा करो नित मेवा रिपुगाता। 24 जिन राया मन वच काया प्रणमु पाया दो साता। श्री पद्म सुपासं शशि गुणरासं सुविधि सुवासं हितकारी। श्री शीतल स्वामी अंतरयामी शिवगतिगामी उपकारी। श्रेयांस दयाला परम कृपाला भविजन वाला जगत्राता। 24 जिनराया मन वच काया प्रणमु पाया दोषाता। वासुपूज्य सुकंतं विमल अनंतं धर्मश्री संतं सुखकारी। कुंथुम वरनाथं तज जग साथं मल्लि सुवासं जगधारी। मुनि सुव्रत सुनमी आत्माने दमी दुर्मति ने वमि तपराता। 24 जिनराया मन वच काया प्रणमु पाया द्योसाता। रिष्ट नेमि बड़ाई नारन ब्याई तोरण जाई छिटकाई। नाग नागिन ताई दिया बचाई पारस साई सुखदाई। जय जय वर्धमानं गुणनिधि खानं त्रिजगभानं सुध ज्ञाता। 24 जिनराया मन वच काया प्रणमु पाया द्योसाता। संसार का फंदा दूर निकंदा धर्म का छंदा जिन लीना। प्रभु केवल पाया धर्म सुनाया भवि समझाया मुनि कीना। कहे रिखति लोकम सदा तस धोकम दो सुख थोकम चित चाता। 24 जिनराया मन वच काया प्रणमु पाया द्योसाता। 24 जिनराया मन वच काया प्रणमु पाया द्योसाता।